प्रतिपाद्यतत्त्वमहिते श्रीदेवी पद्मालये भिक्षां देहि सवित्रि सर्वजगतां मातर्महालक्ष्मी वेदमयीं नादमयीं बिन्दुमयीं परपदोत्यदिन्दुमयीं यन्त्रमयीं तन्त्रमयीं प्रकृतिमयीं नौमि विश्वविकृतिमयीम्। नमः सभायै सर्वेभ्यः स्वागतम्। ज्ञानसरस्वती अभिनवव्यास ब्रह्मश्रीः कंदाडे रामानुजाचार्य स्मृतौ संस्कृतपरिषदा आयोज्यमानायाम् अष्टादश पुराण व्याख्यानमाला परम्परायाम् अद्य 12 व्याख्यानं वर्तते। एतावत्पर्यन्तं पद्मपुराणं, वराहपुराणं, मार्कण्डेयपुराणं, श्रीमद्भागवतपुराणं, नारदपुराणं, वामनपुराणं, मत्स्यपुराणं, ब्रह्मवैवर्तपुराणं, कूर्मपुराणं, ब्रह्मपुराणम् एतानि पुराणान्यधिकृत्य व्याख्यानानि सम्पन्नानि। इदानीं लिङ्गपुराणम् अधिकृत्य व्याख्यातुम् अत्र आभासीयपटले समुपस्थिताः वर्तन्ते आचार्य देवीप्रसाद महोदयाः। तेभ्यः संस्कृतपरिषत् पक्षतः सभापक्षतश्च स्वागतं व्याहरामि। महोदय भवद्भ्यः स्वागतम्। देवीप्रसाद महोदयाः मद्रपुरी मद्रास् संस्कृत कलाशालायां निवृत्त प्रांशुपालरूपेण 30 वर्षाणि यावत् कार्यं कृत्वा निवृत्ताः अभवन्। एते अस्माकं सौभाग्यवशात् लिङ्गपुराणम् अधिकृत्य व्याख्यातुम् अत्र सन्नद्धाः सन्ति। तेभ्यः पुनरेकवारं स्वागतं व्याहरामि। एवमेव अद्यतन सभायाः अध्यक्षाः आध्यक्ष्यं निर्वोढुम् अस्माकं निदेशकवर्यान् संस्कृतपरिषदः निदेशकवर्यान् आचार्य पिन्ना मधुसूदन महोदयेभ्यः स्वागतं व्याहरामि। एवमेव अत्र उपस्थितेभ्यः सर्वेभ्यः संस्कृतविद्वद्भ्यः, संस्कृत अनुरागिभ्यः, श्रोतृभ्यः सर्वेभ्यः अपि स्वागतं व्याहरामि। సార్ మాట్లాడతారా? తర్వాత మధుసూదన్ సార్. ఓకే, అనంతరం సార్. నమస్కారం సార్ ప్రారంభించండి. भवन्तः नमस्कारः. श्रूयते सर, श्रूयते श्रूयते సార్, వినబడుతుంది సార్, మాట్లాడండి. సరే సరే. न आरब्धुं शक्यते वा इति? शक्यते सर, तदेव सूचितमस्ति. परस्पर तपस्सम्पत् फलायित परस्पर प्रपंच माता पितरौ प्राञ्चौ जायापतिस्तुमः वन्दे शम्भुमुमापतिं सुरगुरुं वन्दे जगत्कारणं वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे सूर्यशशाङ्कवह्निनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम्। नमो रुद्राय हरये ब्रह्मणे परमात्मने प्रधानपुरुषेशाय सर्गस्थित्यन्तकारिणे गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। श्री गुरुभ्यो नमः। भीष्माष्टमी
पर्वदिने अत्र संस्कृतपरिषदा भाग्यनगरस्थया आयोज्यमान पुराण परंपरा सभा परंपरासु अद्य लिंगपुराणम् अधिकृत्य वक्तव्यम् इति तेषाम् आज्ञानुसारेण यथासमयं यथामति च उपस्थापयामि। सर्वेभ्यः वरिष्ठेभ्यः विद्वद्भ्यः श्रोतृभ्यः एवं आयोजकेभ्यः संस्कृत अकादम्याः निदेशकवर्येभ्यः श्री पेन्ना मधुसूदन वर्येभ्यः एवं संतोष कुमार डॉक्टर संतोष कुमार इत्यादिभ्यः सर्वेभ्यश्च अकादमी संबद्धेभ्यश्च नमस्कारान् समर्पयामि। इदानीं लिंगपुराणे बहवः तत्र विषयाः उक्ताः सन्ति। शैवपुराणेषु शिवपुराणं, स्कान्दपुराणं, तदनन्तरं च प्राधान्यम् अर्हति एतत् लिंगमहापुराणम् इति। पूर्वमेव अस्माभिः ज्ञातुं स्यात् यत् अत्र शिवः प्रधानतया शिवमाहात्म्यं, शिवक्षेत्रादिमाहात्म्यम् इत्यादिकं विस्तृततया कथितमस्ति इति। सामान्यतया पुराणेषु उच्यमान वर्णनानि नाम सर्गश्च प्रतिसर्गश्च वंशो मन्वन्तराणि च वंशानुचरितं चेति पुराणं पञ्चलक्षणम् इत्युक्तरीत्या सर्गः, सृष्टिः, प्रतिसर्गः एवं वंशः, सूर्यवंशः, चन्द्रवंशः इत्यादि वंशचरित्रं, वंशानुचरितम् इत्येवं मन्वन्तरं, प्रलयः इत्यादि विषयाः बहवः सर्वेष्वपि पुराणेषु प्रायशः दृश्यते। अतः अत्र लिंगपुराणे ये विशेषाः सन्ति तान् यथाशक्ति इदानीं श्रावयामि। भवद्भिः तत्र संस्कृतभाषया वक्तव्यं वा इति आन्ध्रभाषया वक्तव्यं वा इति स्पष्टं वक्तुं शक्यते। यदि सर्वेषाम् अवगतिः स्यात् तर्हि तदानीम् अहम् आन्ध्रभाषायामपि वक्तुं शक्नोमि इत्यतः निवेद्यते। पूर्वमपि पृष्टम्, आन्ध्रभाषया सर्वेषामपि अवगतिः भवति इति सूचितं। यदा कदापि तदापि वक्तुम् अहं प्रयते। तत्र प्रधानतया अस्मिन् पुराणे लिंगोद्भवः, लिंगम् इत्यत्र लिंग्यते इति लिंगम् इत्येवम् उक्तम्। शिवलिंगं तावत् परमात्मस्वरूपं प्रतीकं च भवति। लिंग्यते अनेनेति लिंगम् इति व्युत्पत्तिं च वदन्ति। शैवागमादिषु एवमपि व्युत्पत्तिः दृश्यते। यतश्च लिंगपुराणे शैवागमविषयाः बहवः प्रोक्ताः सन्ति। तथा शैवागमेपि लयं गच्छन्ति भूतानि
संहारे निखिलानि च निर्गच्छन्ति यतश्चापि लिंगोक्तिः तेन हेतुना इत्येवं प्रतिपादितमस्ति। लयं गच्छन्ति भूतानि इति सर्वेषामपि अत्र लयः भवति संहारसमये। अतः यत्र लयं गच्छन्ति तादृश निर्गच्छन्ति यतश्चापि सृष्टिः अपि ततः एव भवति। यतश्च सृष्टिरपि भवति, यतश्च लयः अपि भवति, परिपालनमपि भवति। तादृश महिमा लिंगस्य उक्ता अस्ति। व्युत्पत्तिः एवं दर्शितं लयं गच्छन्ति भूतानि संहारे निखिलानि च निर्गच्छन्ति यतश्चापि लिंगोक्तिः तेन हेतुना इत्येवम् उक्तम्। एवं लिंगपुराणे प्रथमतः तावत् लिंगोद्भवः भेदः अस्ति। ब्रह्मा एवं विष्णुश्च परस्परं तत्र अहमेव उत्तमः, अहमेव श्रेष्ठतरः इत्येवं रूपेण द्वयोः अपि तत्र स्पर्धा आसीत् इत्येवं वर्णितमस्ति। अतः द्वयोः अपि कलह नाम प्राधान्य विषये अहमेव प्रधानः इत्येवं रीत्या तत्र द्वयोः अपि स्पर्धायां परस्परं ते कलहायमानो यदा भवतः तदानीं अकस्मादेव सुवर्णरूपेण अतीव तेजस्तया भूर्भुवस्सुवर्लोकानां 14 लोकान् व्याप्य लिंगं तावत् बहिरागतम् इत्येवं तत्र लिंगोद्भव वर्णने कथितमस्ति। अपृच्छन् भगवान् लिंगं कथमासीदिति स्वयं लिंगे महेश्वरो रुद्रः समभ्यर्च्य कथम् इति इत्येवं तदानीं लिंगस्य आविर्भावः आवयोश्च अभवद्युद्धं सुघोरं रोमहर्षणं द्वयोः अपि। प्रलयार्णव मध्ये तु रजसा बद्धवैरयोः द्वयोः अपि। एतस्मिन् अन्तरे एतत् यदा तदा द्वयोः कलहः आसीत् तदानीम् एतस्मिन् अन्तरे लिङ्गम् अभवच्च आवयोः पुरः विवदमानयोः मध्ये विवादशमनार्थम् एवं सर्वेषामपि लोकानां प्रबोधार्थं च परमभास्वरं ज्वालमाला सहस्र समेतं कालानलशतोपमं च क्षयः यत्र नास्ति एवं वृद्धिरपि नास्ति एवं रूपेण क्षयवृद्धि विनिर्मुक्तम् आदिमध्यान्तवर्जितम् अनौपम्यं यस्य लिंगस्य उपमा एव नास्ति उपमानमेव नास्ति तादृशम् अव्यक्तम् अनिर्देश्यम् अव्यक्तं विश्वसंभवम् तस्य ज्वाला सहस्रेण मोहितो भगवान् हरिः। प्रायशः शिवपुराणेषु शिवस्य प्राधान्यम् अन्येषाञ्च तत्र तदङ्गत्वं तदधीनत्वम् एवं विष्णुपुराणेषु विष्णोः प्राधान्यम् इतरेषाञ्च अप्राधान्यम् इत्येवं देवी भागवतादिषु च देव्याः प्राधान्यम् एवं तत्र भवति। अतः तादृशरीत्या अत्र ईश्वरस्य प्राधान्यम् इत्यतः तत्रापि लिङ्गरूपस्य प्राधान्यम् इति अस्मिन् पुराणे उक्तत्वात् तादृशलिङ्गस्य ज्वालामाला सहस्रेण मोहितः भगवान् हरिः मोहितः आसीत्। मोहितं प्राह मामत्र परीक्षावो अग्निसम्भवम्। तर्हि ब्रह्मापि एवं मोहितः जातः। द्वयोः अपि परस्परं तस्य
अन्तः द्रष्टव्यः आदिः अन्तश्च द्रष्टव्यः इत्येवं रीत्या द्वयोः मनसि आसीत्। तदनुसृत्य भवान् ऊर्ध्वं प्रयत्नेन गन्तुमर्हसि सत्वरम्। भवान् ऊर्ध्वं गच्छतु, अहं च अधः गमिष्यामि इत्येवं विष्णुः अधो भागे अगच्छत्। एवं ब्रह्मा च उपरितनतले। इत्येवं द्वयोः अपि गमनमासीत्। सः वराहरूपमेत्य भूमिं विदार्य अधः गतवान् विष्णुः। एवं ब्रह्मा च हंसत्वं स्वीकृत्य हंसरूपेण ऊर्ध्वं गतः इत्येवं तत्र दृश्यते। पाराहमहमप्याशु हंसत्वं प्राप्तवान् सुराः तदा प्रभृति मामावो हंसो हंस इति। एवं अतीव जवेन 10 योजन विस्तीर्णं 10 योजन पर्यन्तं 100 योजन पर्यन्तं मेरुपर्वत पर्यन्तं एवं गतवन्तौ द्वावपि वर्षसहस्रं द्वावपि लिङ्गस्य आदिम् अन्तं च द्रष्टुं गतवन्तौ। परन्तु अन्तः न दृष्टः एवम् आदिरपि न दृष्टः। तथैव भगवान् विष्णुः श्रान्तः संरक्तलोचनः सर्वदेव भवस्तूर्णम् उत्थितः स महावपुः समागतो मया सार्धं प्रणिपत्य महामनाः मायया मोहितः शम्भोः तस्थौ संविघ्नमानसः त्रापि द्रष्टुम् आशक्तः सन् श्रान्तः विष्णुः च अभवत् ब्रह्मा च एवं श्रान्तः अभवत्। इत्येवं द्वयोः अपि ब्रह्मणः एवं विष्णोश्च नेत्रपथे न गतवान् भगवान्। एवं तत्र पृष्ठतः पार्श्वतश्च अग्रतश्च परमेश्वरं सर्वत्र दृश्यमाने लिङ्गस्वरूपमेव दृश्यते। तादृशलिङ्गस्य मोहेन मायया संविघ्नमानसौ द्वावपि अभूताम्। पृष्ठतः पार्श्वतश्च अग्रतः परमेश्वरं दृष्ट्वा भवतः अन्तः आदिश्च वयं द्रष्टुं न शक्नुमः। तादृश प्रभाववान् सर्वशक्तः इत्येवं तौ द्वावपि स्तुतवन्तौ। तादृश ओङ्कारस्वरूपस्त्वम् इत्येवम् अक्षराणामपि स्वरूपः इत्येवं वर्णमालिका या अस्ति सा अपि तत्स्वरूपा एव ईश्वरस्वरूपा एव इत्येवं मन्त्रैर्महेश्वरं देवं तुष्टावसु महोदयम्। एवं तत्स्तुत्या सन्तुष्टः ओङ्कार स्वरूपः दिव्यं शब्दमयं रूपमास्थाय प्रहसन् स्थितः शब्दमय रूपं धत्ते। अतः एव शब्दस्वरूपमखिलं धत्ते सर्वस्य वल्लभः अर्थस्वरूपमखिलं धत्ते चन्द्रशेखरः इत्येव। अकारस्तस्य मूर्धा तु ललाटं दीर्घमुच्यते इकारो दक्षिणं नेत्रम् ईकारो वामलोचनम्। एवं प्रत्येकम् एकैकस्य अक्षरस्य परमेश्वरस्य यथा वा तत्र पुरुषसूक्ते वर्णनमस्ति तथा अक्षरमालिकायाः वर्णनम्। एकैकम् अक्षरं भगवतः स्वरूपं कथमासीत् किमङ्गं गृहीतवती इत्येवं अकारस्तस्य मूर्धा अकारः मूर्धा परमेश्वरस्य मूर्धा दीर्घः एव। दीर्घः नाम स्वरे विद्यते खलु दीर्घः स दीर्घः ललाटरूपेण आसीत्। एवं इकारः आकारः इकारः दक्षिणं नेत्रम् ईकारः वामलोचनम् इति लोचनद्वयमपि इकार ईकारो इत्येवं रूपेण तत्र दन्तपङ्क्तिः
तालु उदरं नेत्रं हकारः आत्मरूपं वै क्षकारः क्रोधोक्तिः हकारः आत्मरूपं वै मकारो हृदयं शम्भोः महादेवस्य योगिनः मकारः हृदयस्थानभूतः इत्येवं रूपेण प्रत्येकम् एकैकस्य वर्णस्य स्थानम् उक्तमस्ति भगवतः स्वरूपे यद्यदङ्गं यदक्षरं बिभर्ति तत्सर्वमपि वर्णितमस्ति एवं रूप अक्षरमयरूपः वर्णमालिकामयरूपः शब्दस्वरूपः भगवान् आसीत् तदानीं भगवन्तं दृष्ट्वा विष्णुः एवं ब्रह्मा च स्तुतः तदानीम् एकाक्षराय रुद्राय अकाराय आत्मरूपिणे उकाराय आदिदेवाय विद्यादेहाय वै नमः तृतीयाय मकाराय शिवाय परमात्मने सूर्याग्निसोमवर्णाय यजमानाय वै नमः अग्नये रुद्ररूपाय रुद्राणां पतये नमः शिवाय शिवमन्त्राय सद्योजाताय वै नमः वामाय वामदेवाय वरदाय अमृताय च अघोराय अतिघोराय सद्योजाताय रंहसे ईशानाय श्मशानाय अतिवेगाय वेगिने नमोस्तु श्रुतिपादाय ऊर्ध्वलिंगाय लिंगिने इत्येवं रीत्या बहु विस्तृतं स्तोत्रमस्ति नमो भगवते तुभ्यं नागानां पतये नमः ओंकाराय नमस्तुभ्यं सर्वज्ञाय नमो नमः इत्येवं रीत्या लिंगोद्भव समये भगवन्तं परमेश्वरं दृष्ट्वा एवं स्तुतिः कृता अस्ति विष्णुना एवं ब्रह्मणापि शिवस्तुतिः कृता अस्ति द्वयो तदपि अतीव विस्तृततया उक्ते नमो भवाय देवाय इत्याय याजकाय च प्रत्युदीर्णाय दीप्ताय तत्त्वाय अतिगुणाय च इत्येवं रूपेण विस्तृततया लिंगोद्भव समये द्वयोः अपि स्तुतिः उक्ता वर्तते तदनन्तरं च शिवभक्तः श्वेतः इति यथा वा मार्कण्डेयस्य रक्षणम् आसीत् तद्वत् श्वेतो नाम मुनिः कदाचित् आसीत् श्वेत महर्षि అనేటువంటి ముని కుమారకుడు ఉండేటువంటి వాడు శ్రీమాన్ సక్తః సదా సర్వకాలము శివుని అర్చనలో లగ్నమైనటువంటి వాడుగా ఉన్నాడు శ్వేతో ఆ శ్వేతః इति కశ్చన మునిః రుద్రాధ్యాయం శ్రీరుద్రేణ చ ప్రతిదినం शिवार्चनां कृत्वा शिवमेव ध्यायन् आस्ते स्म किन्तु तस्य अल्प आयुः वर्तते अल्पमायुः अतः सः स्वकीय अल्पायुः विचिन्त्य अतीव खेदमाप्नोति स्म तथापि त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् इति रीत्या तादृश रुद्रसूक्तेन मंत्रेण पुण्यात्मा सन् ईश्वरं पूजयामास प्रतिदिनं किं करिष्यति मे मृत्युः तस्य एतादृश विश्वासः आसीत् भगवती त्र्यंबके किं नो मृत्युः करिष्यति इत्येवं मृत्योर्मृत्युः शिवः अस्ति तादृश शिवम् आराधयन् अहं कथं वा मृतः भवेयम् सः अवश्यमेव रक्षिष्यति इत्येवं कः समर्थः इत्येवं रूपेण सः भक्ति विश्वास सहितः सन् ईश्वरं सर्वदा अर्चति स्म तदनन्तरं झटित्येव सः कालः समुपस्थितः येन तस्य मृत्युः अवश्यमेव भवेदिति तदानीं यमः तस्य सकाशे आगच्छति ये हि श्वेता हे श्वेता अत्र आगच्छ हे శ్వేతమునిని చూస్తూ ఆయన చెప్తున్నాడు మాట యమధర్మరాజు అతని యొక్క ప్రాణాలను తీసుకునడం కోసం
అతన్ని సంహరించడం కోసం, మృత్యుపాశములతో బద్ధుణ్ణి చేయడం కోసం అక్కడికి వచ్చినటువంటి వాడై, ఏహ్యేహి శ్వేత అనేన విధినా కిం ఫలం తవ, నువ్వు ఈ విధంగా రుద్రార్చన చేయడం వల్ల, ఈశ్వరుణ్ణి ప్రార్థన చేయడం వల్ల ఏమి ఫలాన్ని నువ్వు పొందగలుగుతావు? నీ యొక్క మృత్యువుని నువ్వు ఆపలేవు, నీ యొక్క మరణాన్ని నువ్వు జయించలేవు. రుద్రోవా భగవాన్ విష్ణు బ్రహ్మావా భవతు, బ్రహ్మావా జగదీశ్వర, జగదీశ్వరుడైనటువంటి ఎవ్వరూ కూడా నీ విధిని కాపాడలేరు. నీ యొక్క జరగవలసిందే. నేను నిన్ను నీ యొక్క ప్రాణములను తీసుకుని రావడం కోసమే వచ్చాను అని చెప్తున్నాడు. అనేన మమ కిం విప్ర రౌద్రేణ విధినాభో, ఈ రుద్రుణ్ణి ఆరాధించడం వల్ల ఏమిటి ఫలం పొందుతున్నావు? ఎవరు నిన్ను కాపాడడానికి వస్తారు? పరిత్రాతుం కస్సమర్థ త్వాం పరిత్రాతు అతః అవశ్యమేవ త్వం మృత్యువశం ఆగచ్చే తత్ర సంశయః ఏవ నాస్తి ఇత్యేవం రూపేణ యదా కాలః నామ యమః ఉక్తవాన్ తదా భైరవ రూపేణ తత్ర స్వరేణ ఉక్తవాన్ తదా సహ అపి భక్తః శ్వేతమునిః హా రుద్ర రుద్రే రుద్ర రుద్రేతి లలాప మునిపుంగవః మునిపుంగవః హా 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 రుద్ర, హే రుద్ర మాం పాహి మాం పాహి ఇత్యేవం రూపేణ మృదన్నాస్తే, అలా గట్టిగా పిలిచాడనమాట. రుద్ర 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 మహాదేవ మహాదేవ మహాలింగ మహాస్వరూప ప్రణతార్తిహర అని వివిధమైనటువంటి ఈశ్వరుని యొక్క నామాలతో రుద్ర రుద్ర అని చెప్పి ఎప్పుడైతే పిలిచాడో కన్నీరు గారుతూ నేత్రేణ బాష్పమిశ్రేణ సంభ్రాంతేణ సమాకులః, చాలా భ్రమించినటువంటి వాడై, సంభ్రాంతుడై, భయభీతుడైనటువంటి పరమేశ్వరుణ్ణి అర్థించాడనమాట. అప్పుడు శ్వేత మహర్షి మళ్ళీ చెప్తున్నాడు, త్వయా కిం కాల నో నాథ చాస్తి చేద్ధి వృషధ్వజ లింగేస్మిన్ శంకరో రుద్ర. ఈ శంకరుణ్ణి లింగాన్ని గట్టిగా ఆలింగనం చేసుకున్నాడు. మనకి మార్కండేయ చరిత్రలో కూడా అట్లా చూస్తాం అనమాట. ఈ శ్వేతముని గాఢంగా ఈశ్వరుని యొక్క లింగాన్ని ఆలింగనం చేసుకుని ఇట్లా అంటున్నాడు అనమాట, నాకు నాథుడైనటువంటి వాడు పరమేశ్వరుడు ఉన్నాడు, వృషధ్వజుడైనటువంటి వాడు వృషవాహనుడు ఉన్నటువంటి నన్ను ఎవరు ఏం చేయలేరు. లింగేస్మిన్ శంకరో రుద్ర, ఈ లింగము ఊరికినే లేదు, లింగముని ఎందుకు ఆలింగనం చేసుకుంటున్నావు అని అడిగాడు యముడు. లింగేస్మిన్ శంకరో రుద్ర, ఈ లింగములో సాక్షాత్తు శంకరుడు ఉన్నాడయ్యా. సర్వదేవ భవోద్భవ అతీవ భవభక్తానాం మద్విధానాం మహాత్మనాం విధినా కిం మహాభవన్యాకు విధి. తలరాతతో పని లేదు, యముడితో బాధ లేదు అని గట్టిగా ఆలింగనం చెప్తున్నాడు. యముని దగ్గర చెప్తున్నాడు, విధినా కిం మహాబాహో గచ్చ గచ్చ యథాగతం, నువ్వు వచ్చినదో చూసుకుని వెళ్ళిపోవయ్యా అని యముణ్ణి మందలిచ్చాడు అన్నమాట. యముడిని అడగంగానే తతో అది వినంగానే ఇంకా కోపం వచ్చేసింది యముడికి. తతో నిశమ్య కుపిత తాదృశ వాక్యాన్ని శ్రుత్వా అత్యంతం కుపిత యథాచే స్మాకం ఎత్ర తిరస్కారः భవతి తత్ర క్రోధः అధికతయా భవతి ఖలు. తాదృశరీత్యా పరమేశ్వరస్య క్రోధः యమస్య అత్యధికः క్రోధः సంజాతः. తాదృశ క్రోధేన తీక్ష్ణదంష్ట్రో భయంకరः తీక్ష్ణదంష్ట్రः ఉచ్చైః శ్వేతం ఆహ్వయన్ తస్య శ్వేతస్య వచనం శ్రుత్వా సింహనాదం పృథక్ కృత్వా సింహనాదం కృత్వా స్వకీయ పాశాన్ ఆస్ఫాట్య పునః పునః తం శ్వేతమునిం బబంధ యమపాశైః స్వకీయ పాశైః బబంధ ఇత్యేవం వదతి. లింగేస్మిన్ సంస్థిత శ్వేతః తవ రుద్రో మహేశ్వరः. ఓహో ఏవం వా అత్ర లింగే పరమేశ్వరः విద్యతే వా ఆగచ్చతు ఇదాनीं. यदि तत्र सदाशिवः अस्ति लिंगेऽस्मिन् संस्थितश्चेत् हे श्वेत तव रुद्रः महेश्वरः अत्रैव अस्ति चेत् निश्चेष्टः सः अत्र तिष्ठति खलु. तस्मात् किमपि भवन्तं त्रातुं सः कोऽपि नागतः तस्मात् लिंगात्
निश्चेष्टसौ महादेवः कथं पूज्यो महेश्वरः, कथं महेश्वरं विश्वसिसि? सः मद्वशः आयातस्त्वम् इदानीं यमलोकं गन्तुम् उद्युक्तो भव इत्येवं यमस्य वाक्यं श्रुत्वा अत्र लिङ्गं तूष्णीमेव अस्ति खलु, तस्मात् कोऽपि न निर्गतः बहिः इत्येवं रूपेण तस्य वाक्यं श्रुत्वा शिवः झटित्येव लिङ्गात् तत्र आविर्भूतः अस्ति। त्वरन् विनिर्गतः परं परः शिवः स्वयं त्रिलोचनः त्र्यम्बकोऽम्बिकासमम् अंबयासमं सनन्दिना गणेश्वरी ससज्ज जीवितं क्षणात् भवं निरीक्ष्यते वै भयात् पपातशा चाशु वै बली मुनेस्तु सन्निधौ द्विजाः त्वरन् विनिर्गतः परं परः शिवः स्वयं त्रिलोचनः सः झटित्येव यमस्य वाक्यं श्रुत्वा तिरस्कारवाक्यं तृणीकृतजगत्त्रयः इत्येवं रीत्या यदा सः वाक्यं विसृष्टवान् तदानीं झटित्येव लिङ्गात् लिंगम शिलारूपमेव अस्ति, तस्मात् कोऽपि नागतः इत्येवं वाक्यं श्रुत्वा झटित्येव ईश्वरः सदाशिवः तस्मात् लिंगात् आविर्भूतः त्र्यम्बकः अंबिकया समम् उमया सहितः सन् तत्र झटित्येव आगतः उच्चैः नादं कृत्वा यथा वा प्रलयसमये तस्य नादः भवति तथा अतिघोरं नादं कृत्वा ईश्वरः बहिः निर्गतवान्। निरीक्षणेन वै मृतं भवस्य विप्रपुङ्गवाः तत्र अन्तकस्य अन्तकः आगतः, सः अन्तकस्य अन्तकः निरीक्ष्य च अन्तकान्तकम् झटित्येव स्वकीयशूलेन यमं घातितवान्, यमं मारितवान्। विनेदु उच्चमीश्वरा सुरेश्वरा महेश्वरं प्रणेमुरम्बिकामुमां मुनीश्वरास्तु हर्षिताः। एवं हर्षिताः सर्वेपि देवाः तम् अस्तुवन्। यमः तत् सद्यः एव शूलेन संहृतः, स्वकीयशूलेन नाम महेश्वरस्य शूलेन मारितः अधस्तात् भूमौ पतितः आसीत्। तं यमं च दृष्ट्वा सर्वेपि जनाः सर्वेपि देवाः सर्वेपि मिलित्वा ईश्वरं स्तुवन्ति स्म। अहो निरीक्ष्य चान्तकं मृतं सदा तदा सुविस्मिताः अत्यंत आश्चर्यचकिताः एतादृश उग्ररूपं कदापि न दृष्टवान्। भक्तसंरक्षणाय एतादृश रूपं गृहीतवान् परमेश्वरः। एतादृश क्रोधेन यमस्य यमः नाम अन्तकस्य अन्तकोऽहम् इति वेणीसंहाररीत्या भीमस्य वचनरीत्या अन्तकस्य अन्तकः भीमः नास्ति, वस्तुतः तत् अन्तकस्य अन्तकः परमेश्वरः एव। यमसंहारः इति यमसंहारं कृतवान् इत्यतः कालकालः इत्यपि तस्य नाम तदा प्रभृति आसीत्। मार्कण्डेय रक्षणार्थं यथा वा तत्र यमं संहृतवान् तद्वत् यत्र लिङ्गपुराणे श्वेतं महामुनिं रक्षितुं भगवान् झटित्येव स्वकीयरूपं स्वीकृत्य यमं संहृतवान्। एवं महेश्वरेण शिक्षितः यमः अधस्तात् पतितः आसीत्। सः झटित्येव महेश्वरं महेश्वरस्य च अनुगो गणेश्वरः विनायकः एवं कार्तिकेयः एवं पार्वती एतादृश कुटुम्बसमेतः सपरिवार समेतः परमेश्वरः तदानीं भक्तसंरक्षणार्थम् आविर्भूतः आसीत्। क्षणादेव मृत्युस्तावत् मृत्युंगतः तदा प्रभृति मृत्युंजयः इत्यपि तस्य नाम आसीत्। तस्मात् मृत्युंजयं चैव भक्त्या सम्पूजयेत् द्विजाः। अतः मृत्युजयार्थं नाम मरणजयार्थं मृत्युंजयं सदा प्रणमेत्। देवः वा भवतु मनुष्यः वा भवतु सर्वेपि यदा यदा तेषां तत्र भीतिः आसीत्, मृत्योः भीतिः मरणात् भीतिः
व्याधितः भीतिः इत्येवं यदा यदा आसीत् तदा तदा अस्माकं मृत्युञ्जयं त्र्यम्बकं यजामहे इत्यादि मन्त्रैः स्तुत्वा तम् अर्चयित्वा समर्च्य अभ्यर्च्य तादृश भयान् मुक्ताः भवेम इत्येवं बहुना किं प्रलापेन सम्यस्य अभ्यर्च्य वै भवं भक्त्या च अपरया तस्मिन् विशोकात् वै भविष्यत विशोकाः शोकरहिताः भविष्यत ईश्वरस्य अतः एव ज्योतिषशास्त्रे तत्र तत्र सर्वत्रापि प्रायश्चित्तार्थम् एतादृश भीतिनिवारणार्थम् एवं मृत्यु तरणार्थं मृत्युभय निवारणार्थं च एतादृश ईश्वरस्य आराधनम् अवश्यमेव कर्तव्यम् इत्येवं रीत्या अन्तेपि वयं वदामः तस्य माहात्म्यम् अन्ते वर्णितमस्ति तद् उत्तरत्र पश्यामः यदि समयः अस्ति न दानेन न तपसा न विद्यया यज्ञैः होमैः व्रतैः वेदैः योगशास्त्रैः निरोधनैः प्रसादे नैव सा भक्तिः शिवे परमकारिणे कारणे सा भक्तिः ईश्वरस्य भक्त्या एव मृत्युं तरेत् मनुष्यः मृत्युं जयेच्चापि अतः विधिः यथा कथञ्चित् भवतु विधिम् अतिक्रम्यापि अस्माभिः तत्र दीर्घम् आयुः प्राप्तुं शक्यते इत्येवं महादेव प्रसादेन उदितो मृत्युः यथा तथा सः श्वेतेन यथा वा तत्र दीर्घायुः प्राप्तमस्ति तथा मुनिवरेण तथा महादेव प्रसादेन सर्वेपि तदीय आराधनेन च तदीय प्रसन्नतां प्राप्य दीर्घायुषः भवेम इत्येवं रूपेण तत्र तादृश कथा अस्ति एवं तदनन्तरं च स्तुतिः शिवस्तुतिः तदा अत्र प्रधानतया लिङ्गपुराणे शिवस्तुतयः अत्यधिकतया सन्ति प्रत्येकं तदनन्तरं भस्मधारणम् अवश्यमेव कर्तव्यम् इत्येवं भस्मनः प्राधान्यं तदा प्रभृति लोकेषु लोके भय निवारणार्थम अशुभ निवारणार्थं च लोके रक्षार्थम आत्मनः रक्षार्थं च भस्म अवश्यमेव धारयेत् इत्येवं भस्मनः धारण विशेष धारणम् अवश्यमेव भस्मना क्रियते रक्षा भस्मना रक्षा क्रियते इत्यतः भस्म धारणम् अवश्यमेव कर्तव्यं भस्म स्नानमपि तदा स्नानं कर्तुम् अशक्यं तदा आग्नेयं स्नानं भस्म स्नानम् इत्येवं रूपेण वारुणस्नानम् आग्नेयस्नानम् इत्येवं स्नानं वर्तते वारुणस्नानं तु अस्माभिः क्रियते जलेन तदभावेपि तदनन्तरमपि अस्माभिः भस्मस्नान विशुद्धात्मा भस्मस्नानेनापि विशुद्धात्मा भवति इत्येवं रूप्य भस्मनः महिमा यो यः भस्म धारयति सर्वतः धारयति तम् अहम् अवश्यमेव रक्षामि इत्येवं भगवता उक्तम् इत्यतः पाशुपतव्रते विशेषतः पाशुपतव्रतं नाम पशुपतेः आराधनमेव पशूनां पतिः इत्यतः सर्व परमात्मनः विविक्ततया ये वर्तन्ते ते सर्वेपि पशवः एव तथा तेषां पाशादिकं भवति पति पशु पाश पशुः पाशः इत्येव तादृश पाशस्य विमोक्षणमेव मोक्षः इत्येतत् तादृश पाश विमोक्षणं केन कर्तुं शक्यते परमेश्वरेण एकेनैव कर्तुं शक्यते इत्येवं तत्र पुराणे उक्तमस्ति तादृश शक्तिमान् भगवान् परमेश्वरः एकः एव यः पशूनां पतिः पशूनां सर्वेषां हृदये विद्यमानस्य पाशस्य छेत्ता जननमरणरूप एतादृश पाशस्य छेत्ता राग विरागादिकं यदा वर्तते मनसि वर्तते कामक्रोध लोभ मोह मदमात्सर्यादिकम् एवं रागः द्वेषः इत्यादिकमपि तस्य सर्वस्यापि पाशस्य अयं स्थूलः अयं कृशः अयं दीर्घः अयं ह्रस्वः
अयम् उत्तमः अयम् अधमः इत्येवं रीत्या इयं स्त्री नारी वर्तते अयं पुरुषः वर्तते इत्येवं रीत्या भेदः यदा भवति तादृश मायाविष्टः यदा भवति तदा पाशः अवश्यमेव भवति। तादृश माया एव पाशरूपेण उच्यते। तादृश पाशस्य विमोक्षणं तावत् पशुपतिरूपः रूपेण ईश्वरेणैव कर्तुं शक्यते, न अन्येन इत्येवं रीत्या पशुपतिः इत्येवं तस्य नाम। अतः एव सा वदति एवं रूपेण कर्तव्यम् इत्येवं रूपेण भत्सनात् सर्वपापानां भासनात् परमात्मनः भस्मेति गीयते सद्भिः वेदान्तेषु आगमेषु च इत्येवं भस्म शब्दस्य व्युत्पत्तिः कथिता अस्ति। अतः भत्सनात् सर्वपापानां सर्वेषामपि पापानां प्रायश्चित्तार्थं व्यपोहनार्थं भस्मधारणम् अवश्यमेव कर्तव्यं। भासनात् परमात्मनः तद्धारणेन परमात्मनः भासः भवति, बोधः भवति, स्वकीय हृदये विद्यमानं नाम आत्मान् अविनाभावेन वर्तते। अत्र लिङ्गपुराणे तावत् शिवविष्णोः द्वयोः अपि अभेदः एव कथितः। क्वचित् पुराणेषु दृश्यमानरीत्या तत्र परस्परं द्वेषः इत्येवं भेदः इत्येवं नास्ति। विष्णोः अपि महिमा अपि अत्र कथितः अस्ति। एवं शिवस्य महिमा प्राधान्येन कथितः अस्ति, किन्तु तत्र तत्र विष्णोः स्तुतिः अपि अस्माभिः द्रष्टुं शक्यते। अतः अभेदरूपेणैव अत्र प्राधान्यम्। किञ्च ईश्वरं शिवम् अधिकृत्य अधिकतया विद्यमानात् शिवे कुटुम्बे एवं शिवस्य अङ्गभूततया लिङ्गभेदाः एवं लिङ्ग अर्चना यथा कथं कर्तव्या इत्येवं रीत्या उक्तमस्ति। प्रकृते भस्मनः धारणं तावत् भस्मेति गीयते सद्भिः भर्त्सनात् सर्वेषामपि पापानां व्यपोहनात् भस्म इति कथ्यते। पुराणेषु एवं आगमेषु च कथितमस्ति इत्येवं भस्मधारणस्य प्राधान्यम् उक्तमस्ति। तदनन्तरं च क्षुपदधीति संवादः इति अस्ति। द्वयोः अपि तस्य कलहः आसीत् इत्येवं किञ्चित् चरितम् उक्तमस्ति। तस्य प्राधान्यम् अधिकतया नास्ति इति तत् त्यज्यते। एवं रूपेण मन्वन्तरकथनम् इत्येवं प्राधान्यतः लिङ्गपुराणं तावत् भागद्वयोपेतं वर्तते। पूर्वभागः उत्तरभागश्चेति। पूर्वभागे तावत् तत्र 800 सर्गाः अध्यायाः सन्ति पूर्वभागे। उत्तरभागे तावत् 55 अध्यायाः सन्ति। प्रायशः अध्यायाः अतीव लघुभूताः एव सन्ति। अस्माभिः एतादृश विस्तृत पुराणे प्रधानतया रुद्र अर्चनं, लिङ्ग अर्चनं, लिङ्गस्य स्तुतिः इत्येवं रीत्या चलति पुराणम् एतत्। अनन्तरं च प्राधान्यं वहति नन्दिकेश्वरस्य उत्पत्तिः। नन्दिकेश्वरस्तावत् अस्माभिः असकृदेव पूज्यते, शिवानुचरः इत्येवम् अस्माभिः श्रूयते। శివుని యొక్క అనుచరుల్లో అత్యంత ప్రధానమైనటువంటి వాడు, శివునికి సమానమైనటువంటి వాడుగా మనం నందికేశ్వరుణ్ణి చూస్తున్నాం। నందికేశ్వరस्य उत्पत्तिः कथमासीत् इति अस्माभिः ज्ञातव्यम्। अस्मात् पुराणात् ज्ञातुं शक्यते। कदाचित् शिवपुराणे इत्यादि पुराणेषु अपि कथितम् भवेत् अस्ति, तथापि लिङ्गपुराणप्रस्तावे तद् अवश्यमेव वक्तव्यमिति रीत्या नन्दिकेश्वरस्य चरित्रं नाम उत्पत्तिः, तस्य गाणपत्यं नाम गणपति गणस्य प्राधान्यं गणपतिरूपेण न तु विनायकरूपेण
गणाधिपत्यरूपेण अधिपतिरूपेण कथं तत्र ज्ञातवान् इत्येवं वयं द्वित्रिवाक्ये पश्यामः। तत्र पुरा तावत् शिलादः इति कश्चन शिवभक्तः आसीत्। शिलादः इति नाम तस्य नाम। शिलाम् अत्ति अश्नाति इति शिलाशनः इत्यपि अस्ति। शिलादः अत्ति इति शिलादः इत्येव। शिलाम् अत्ति इति शिलादः इत्येव। तादृश तपः आचरितवान् इति। यथा वा तत्र वदन्त्यपर्णेति च तां पुराविदः इति कालिदासः वदति। पर्णमपि त्यक्त्वा विशीर्णपर्णद्रुमम् स्वयं आहारं त्यक्त्वा स्वयं पतितं। पतितानि पत्राणि केवलं स्वयं पतितानि पत्राण्येव आहृत्य सा आहाररूपेण स्वीकृतवती इत्येवं कालिदासः स्वयं विशीर्णं द्रुमपल्लवानि पल्लवा इत्येवं पत्राणि गृहीतवती इत्येवं कालिदासः वदति। वदन्ति अपर्णेति च तां पुराविदः अपर्णा। पर्णमपि तदनन्तरं सा पर्णान्यपि स्वीकर्तुम् आहाररूपेण स्वीकर्तुं त्यक्तवती, स्वीकारं त्यक्तवती इत्येवं रूपेण तदा पर्णमपि त्यक्तवती तपसि तपः समये इत्यतः तस्याः अम्बिकायाः उमायाः अपर्णा इति नाम इति कालिदासः यथा वदति तथा अत्र शिलां केवलम् अत्ति इत्येवं तीव्रतपसा महेश्वरं नाम महादेवम् ईश्वरं शिवम् आराधयन् आस्ते। अतः तस्य शिलादः इति नाम। शिलाशनः इत्यपि कदाचित् दृश्यते। अर्थः एकः एव। सः सर्वदा ईश्वरमेव ध्यायन् आस्ते। एवं दिव्यवर्षसहस्रम् एवम् आराधितवान् अस्ति। सः तस्य शरीरं तावत् वल्मीकैः आवृतम् आसीत्। वल्मीकेन आवृतांगश्च लक्ष्य कीटगणैः मुनिः। एवं कीटगणैः दष्टः वज्रसूचीमुखैः रक्तकीटैः अपि आहारतया स्वीकृतः। निर्मांसः అంటే శరీరంలో ఉండేటువంటి అస్థి మాంసాదులన్నీ కూడా అవి భుజించేశాయన్నమాట ఆ యొక్క కీటములు, క్రిమి కీటకములు. అలా పుట్ట ఏర్పడిపోయింది. ఆ పుట్ట మధ్యలో ఆయన తపస్సు చేస్తున్నాడు. ఆ శరీరం నుంచి ప్రవహించేటువంటి రక్తమంతా ప్రవహిస్తూ మాంసరహితుడుగా అయిపోయాడు కాలానికి, కొంచెం కాలానికి. అస్థిశేషో భవత్ పశ్చాత్ తమమన్యత శంకరః. కేవలము అస్థి మాత్రమే మిగిలినది, ఎముకలు మాత్రమే మిగిలినాయి అని చెప్తున్నాడు అనమాట. అస్థిశేషః భూత్ సహ శిలాదః భగవతః శివస్య భక్తః నిర్మాంసత్వాత్ రుధిరరాహిత్యాత్ శరీరం కిమపి నాస్తి కేవల అస్థిశేషः సంజాతः. తదానిం झटित्येव परमेश्वरः तत्र आविर्भूतः तस्य पुरतः। आविर्भूय पृष्टवान् किं ते अभीष्टम् इत्येवं पृष्टवान्। तपसस्तस्य तपसा प्रभुस्तुष्टः शङ्करः तुष्टः तेन तपसा तुष्टः शङ्करः झटित्येव तस्य पुरतः आविर्भूय पृष्टवान् हे महर्षे किम् अपेक्षितं ते, किम् अभीष्टं तव, किमर्थं तपः एतादृशम् आचरसि इत्येवं रूपेण पृष्टः सन् तपसानेन किं कार्यं भवतस्ते महामते इत्येवम् उक्त्वा यदा उक्तवान् तदा सः प्रार्थितवान् हे परमेश्वर, हे अनाथरक्षका, भवता मे मनसि विद्यमान क्लेशः व्यपोहितव्यः, अवश्यमेव निवारणीयः। मनसि विद्यमानस्य खेदस्य कारणम् एवं एतादृश तीव्र तपसश्च कारणं किम् इति चेत् अहं किं कार्यं भवतस्ते महामते ददा पुत्रः अपेक्षितः मे, सः पुत्रवरं मे देहि इत्येवं पृष्टवान्। నాకు ఒక సత్పుత్రుణ్ణి ఇవ్వవలసినదిగా కోరుతున్నాను. మధ్య మధ్యలో ఆంధ్ర భాషలో చెప్పమని వారు కోరడం వల్ల అక్కడక్కడ నేను కొంచెం తెలుగులో చెప్తున్నాను, ఏమనుకోకండి.
తుష్టస్తవ దదామి పుత్రం సర్వజ్ఞం. పరమ సంతుష్టుడైనటువంటి వాడు, భక్తర సంరక్షకుడైనటువంటి పరమేశ్వరుడు వెంటనే వరప్రదాత అయినటువంటి వాడై, హే మహామునే శిలాద, నీకు ఇప్పుడే పుత్రుణ్ణి ప్రసాదిస్తున్నాను. సర్వశాస్త్రములు చదివినట్టు సర్వశాస్త్ర పారంగతుడైనటువంటి వాడు, సర్వజ్ఞుడైనటువంటి వాడు ఒక పుత్రుణ్ణి నీకు ప్రసాదిస్తున్నాను అని చెప్పాడనమాట. దదామి పుత్రం సర్వజ్ఞం సర్వశాస్త్ర విశారదం తతః ప్రణమ్య దేవేశం స్తుత్వా ఉవాచ. అలా ఈశ్వరుణ్ణి ప్రార్థించంగానే ఆయన ప్రసన్నుడై పుత్రుణ్ణి ఇచ్చాడనమాట. శిలాదుడు చెప్తున్నాడు, భగవన్ దేవదేవేశ త్రిపురార్తన శంకర అయోనిజం మృత్యుహీనం పుత్రమిచ్చామి అన్నాడు. నాకు ఇటువంటి పుత్రుడు అక్కర్లేదు. సామాన్యంగా గర్భము నుంచి ఉద్భవించినటువంటి పుత్రుడు కాదు నేను అడిగింది. అయోనిజం, గర్భము నుంచి పుట్టినవాడు కాకుండా అయోనిజుడైనటువంటి వాడు, మృత్యువు లేనటువంటి ఒక పుత్రుణ్ణి నేను కోరుకుంటున్నాను అన్నాడు. తవ పుత్రో భవిష్యామి అనగానే పరమేశ్వరుడు మరణం లేకుండా ఎట్లా ఉంటుంది? సామాన్యుడైతే. సామాన్యంగా పుత్రుడైనటువంటి వాడికి ఏ పుత్రుడైనా కూడా, ఎంత వరప్రదాత అయినా కూడా మరణము లేకుండా ఉండదు. భీష్ముడు అంతటి వాడికి స్వచ్ఛంద మరణం అని చెప్పాడు. చిరంజీవులైనటువంటి వాళ్ళు తప్ప మిగిలిన వాళ్ళందరికీ మరణము అనేటువంటిది సాధారణం. అప్పుడు భక్తుడు ఇటువంటి తీవ్రమైనటువంటి ఒక ఇచ్చ కలిగిన ఒక వరాన్ని కోరాడు. మృత్యువు లేనటువంటి పుత్రుణ్ణి నాకు ప్రసాదించమని అడగంగానే ఆయన మృత్యువు లేనటువంటి పుత్రుణ్ణి ప్రసాదించడానికి ఇంకా అందుకని ఏం చేశాడు? ఆ పరమేశ్వరుడే పుత్రుడుగా పుట్టాడు. తవ పుత్రో భవిష్యామి నందినాంనా త్వయోనిజ. గర్భము నుండి పుట్టినవాడు కాకుండా అయోనిజుడైనటువంటి వాడుగా నేనే నీకు నంది అనే పేరుతో పుత్రుడుగా ఆవిర్భవిస్తాను. కాబట్టి ఆ యొక్క పరమేశ్వరుడికి ఎంత మహిమ ఉన్నదో దానికి సమానమైనటువంటి మహిమ పరాక్రమములు కలిగినటువంటి వాడు నంది అనేటువంటి. పితా భవిష్యసి మమ పితుర్వై జగతామునే. జగత్తంతటికి పితా, తండ్రిగా నువ్వు ఉంటావు. అంటే జగత్తులంతటికి తండ్రి సమానుడైనటువంటి తండ్రి అయినటువంటి నేను నీకు పుత్రుడిగా ఉంటాను, నాకు నువ్వు తండ్రిగా అవుతా ఉంటాడు. పితా భవిష్యసి మమ పితాత్వం భవిష్యసి ఇత్యేవం ఉక్త్వా మునిం ప్రేక్ష్య ఉక్తవాన్. ఏవం తేన స్తుతః, శిలాదేన స్తుతః పరమేశ్వరః స్వయం నంది రూపేణ అవశ్యమేవ అవతరిష్యామి ఇత్యేవం తస్య వరప్రదానం కృత్వా తత్రైవ అంతరధీయత. సయేవ పుత్రః నంది రూపేణ జాతవాన్. తదానీం యదా సహ ఈశ్వరः నంది రూపం స్వీకృత్య తస్య పుత్రరూపేణ జాతవాన్ తదానీం ఝటిత్యేవ పుష్పవర్షం అభూత్ ఇత్యేవం వవర్షుస్తదా పుష్కరావర్తకాద్యా జగుఃఖేచరా కిన్నరా సిద్ధసాధ్యాః బ్రహ్మాద్యాः తుష్టువుః బ్రహ్మాద్యాः సర్వేపి తుష్టువుః సర్వేపి సంతుష్టాః. అత ఏవ తస్య నంది ఇతి నామ. పరమేశ్వరः త్వయాహం నందితో యస్మాత్ నంది నామ్నా సురేశ్వర ఇత్యేవం నంది శబ్దస్య వ్యుత్పత్తిం తాదృశ తన్నామ్నః కారణం ఉక్తవాన్. వత్సవత్స మహాభాగ పాహి మాం పరమేశ్వర త్వయాహం నందితో యస్మాత్. పరమేశ్వరేణ నందితః తోషితః స్వయమేవ పరమేశ్వరः సర్వాన్ ఆనందయితుం నంది రూపం స్వీకృతవాన్ ఇత్యతః తస్య నామ నంది ఇత్యభవత్. తస్మాన్ నందయ మాం నందన్. హే నందిన్, త్వం మమ పుత్రో భూత్వా ఇదానీం పరమేశ్వరమపి నందసి మామపి నందయసి పరమేశ్వరమపి నందయసి లోకాన్ దేవతాశ్చ సమస్తాన్ నందయసి. అతః సర్వజగన్నందకః త్వం అతః త్వన్నామ నందః నంది ఇత్యేవం తత్ర పితామహాదిభిః దేవైశ్చ స్తుతః
नन्दिकेश्वरः सञ्जातः तादृश नन्दिकेश्वरस्य अपार महिमा वर्तते परमेश्वरस्य यः प्रभावः वर्तते तादृशप्रभावः नन्दिकेश्वरस्याप्यस्ति इत्येवं महादेवः तुष्टः सन् तादृश नन्दिनं सर्वदा स्व नाम ईश्वरस्य भक्त्याविष्टम् ईश्वर भक्त्यां रतः इत्यस्मात् कारणात् गाणपत्यमपि सः दत्तवान् इत्येवं वर्णितमस्ति। तस्य नन्दिकेश्वरस्य गाणपत्याभिषेकः इत्येवं वर्तते। अतः ईश्वरं यदा यदा प्रणन्तुं गच्छति तदा तदा प्रथमतः नन्दी नमस्कारः कार्यः इत्येवमपि नियमः तत्र दृष्टः इत्येवम् अत्र वर्णितमस्ति। तादृश नन्दिकेश्वरस्य गाणपत्य अभिषेकं कृत्वा गाणपत्यस्थाने नन्दिकेश्वरस्य अभिषेकः सञ्जातः। तादृश अभिषेकः अपि तत्र वर्णितः अस्ति। तदनन्तरं च वासिष्ठवंशः प्रधानतया वर्णितः अस्ति। वासिष्ठवंशः नाम वसिष्ठस्य पुत्रः शक्तिर्नाम आसीत्। सः राक्षसेन भक्षितः आसीत् शापात्। राक्षसो रुधिरो नाम वसिष्ठस्य सुतं पुरा। रुधिरः नाम राक्षसः वसिष्ठस्य पुत्रं शक्तिं भक्षितवान्। भक्षयामास शक्तेश्च शापात् सहानुजैः वसिष्ठस्य पुत्रान् सर्वानपि खादितवान् इत्येवं ते अत्र वर्णितवन्तः। कल्माषपादः एव एवं चोदितः इत्येवं वर्णितम् अस्ति। भक्षितः स इति श्रुत्वा वसिष्ठः तेन रक्षसः एवं राक्षसेन एवं खादितः स्वपुत्रः इति श्रुत्वा अरुन्धती वसिष्ठः द्वावपि अत्यन्त शोकाविष्टौ अभूताम्। एवं तस्य स्नुषा अपि आसीत्। सा अपि शोकाविष्टा भर्तृविहीना सञ्जाता। तस्य अदृश्यन्ती इति तस्य नाम। तादृश अदृश्यन्तीमपि श्रुत्वा अतीव खिन्नः सञ्जातः। शक्तेः पत्नी अदृश्यन्ती इति। एवं स्नुषामुपालभ्य मुनिं च अरुन्धतीं चिता। अरुन्धती वसिष्ठस्य अरुन्धती वसिष्ठः द्वावपि अतीव खिन्नौ आस्ताम्। तदानीम् ईश्वरस्य अनुग्रहेण सः पुनः अपि जातः इत्येवं। तस्य बहु चरित्रमस्ति। तस्य पुत्रः कश्चन आसीत्। सा गर्भवती तदानीं। तदनन्तरं च तस्याः स्नुषायाः वसिष्ठस्य स्नुषायाः अस्ति अदृश्यन्ती इति तस्याः अपि पुत्रः कश्चन जातः। यतः कथञ्चित् गर्भं रक्षित्वा तदनन्तरं ततः सा सूततनयं सा प्राप्तवती शक्तेः पत्नी। असूतसा दितिर्विष्णुं यथा स्वाहा गुहं सुतं। यथा वा गुहं सुतं प्राप्य सन्तुष्टवती तथा इयमपि अदृश्यन्ती नाम वसिष्ठस्य स्नुषा पुत्रं प्राप्तवती। सा एव पराशरः। पराशरः कदाचित् पृष्टवान् मम पिता कः इत्येवं दृष्टवान्। किमर्थं एतो वसिष्ठः एवं अरुन्धती स्वकीय माता च रुदन्ति इत्येवं तस्य रोदनस्य कारणं पृष्टवान्। कारणं ज्ञात्वा पिता तावत् इदानीं मृतः इति ज्ञात्वा अतीव खिन्नः आसीत्। राक्षसानां सर्वेषामपि नाशाय सः उक्तवान्। कुतः राक्षसेनैव खलु भक्षितः। अतः राक्षसानां सर्वेषामपि निर्मूलनम् अस्माभिः कर्तव्यम् इति रीत्या तपः चचार। ईश्वरं प्रार्थितवान्। नीलरुद्रं च शाक्तेयः तथा रुद्रं च शोभनम्। रुद्रमपि
रुद्रमधिकृत्य तपः कृतवान् इत्येवं वर्ति। तदनन्तरम् ईश्वरः प्रसन्नः अभूत्। तदानीं सः उक्तवान् सर्वेषामपि राक्षसानां नाशः अपेक्षितः, एवम् अहं मम पितरं द्रष्टुम् इच्छामि इत्येवम् उक्तवान्। पिता तावत् स्वर्गं गतः, कथम् आनेतुं शक्यते? तथापि परमेश्वरस्य अनुग्रहेण परमेश्वरः स्वभक्तानाम् इच्छां पूरयति इति कृत्वा पराशरस्य भक्त्या प्रसन्नः रुद्रः नाम परमेश्वरः स्वयं तस्य पितरं प्रदर्शितवान्। एवं अरुन्धती वसिष्ठौ एवं तस्य माता या वर्तते अदृश्यन्ती, सा अपि स्वकीय भर्तारं दृष्ट्वा आनंद बाष्पं त्यक्तवती, आनंद बाष्पाकुल आनना आसीत्। एवं सर्वेषामपि मनसि यः खेदः पितुः मरणरूपः आसीत्, नाम पुत्रस्य वा तस्य पराशरस्य पितुः वा मरणेन वियोगेन आसीत्, तादृश दुःखं तावत् इदानीं सर्वमपि व्यपोहितं परमेश्वरेण इत्येवं सः पुनः अपि प्रार्थितवान्, राक्षसानां सर्वेषां विनाशः भवतु इति। तादृश क्रोधः युष्माभिः त्वया न कर्तव्यः इत्येवं परमेश्वरः पराशरम् उपदिष्टवान्। यशसः तपसश्चैव क्रोधो नाशकरः स्मृतः। स्वकीय यशः एवं क्रोधः तपसश्चापि नाशः भवति केन? क्रोधेन। अतः क्रोधः न कर्तव्यः इत्येवम् उपदिश्य तत्रैव अन्तर्धानम् अभवत् परमेश्वरः। इत्येवं रूपेण वसिष्ठ शक्ति एवं तत्पुत्रस्य पराशरस्य च वर्णनम् आसीत्। तदनन्तरं च दण्डीकृत शिवसहस्रनाम स्तोत्रम् अत्र अस्ति। महाभारते विद्यमान शिवसहस्रनाम स्तोत्रमेव अत्रापि अस्ति। मया तदपि दृष्टम्, एतदपि सम्पूर्णतया दृष्टमस्ति। तत्र नाम्नामपि भेदः कोऽपि नास्ति द्वयोः अपि। अत्र विष्णुसहस्रनाम तावत् भीष्माष्टमी खलु अद्य, अतः भीष्म युधिष्ठिर संवाद मध्ये यथा वा विष्णुसहस्रनाम स्तोत्रम् आयाति तथा शिवसहस्रनाम स्तोत्रमपि अस्ति महाभारते। तद् सर्वैः अपि न अवलोक्यते प्रधानतया, परन्तु एतदपि ज्ञातव्यं यत् तत्र विष्णुसहस्रनामवत् शिवसहस्रनामस्यापि नाम्नः अपि उपदेशः तत्र अस्ति महाभारते। एवं अत्र तण्डिः इति शिवस्य अतः अनुचरः यः अस्ति, तण्डिना कृतं शिवसहस्रनाम स्तोत्रम् अत्र अस्ति। नाम्नां सहस्रं रुद्रस्य ब्रह्मणा कथितं पुरा, तेन नाम्नां सहस्रेण तण्डिसंज्ञं स्तुत्वा तण्डिर्महेश्वरं लब्धवान् गाणपत्यम्। एवं परमेश्वरस्य उपासनया तण्डिर्नाम महर्षिः गाणपत्यं गणाधिपत्यं लब्धवान् इत्येवं वदति। ततस्मात् नृपो लब्ध्वा तण्डिना कथितं भूयात्। तादृश तण्डिः एव इदानीम् अत्रापि शिवसहस्रनामम् उपदिष्टवान् अस्ति। एवं शिवसहस्रनाम्नः अनन्तरं त्रिपुरदाहः वर्णितः अस्ति। అందరికీ విజ్ఞాపన త్రిపురదాహం, త్రిపురాసుర సంహారం అనేటువంటిది చాలా ముఖ్యమైన ఘట్టంగా చెప్తున్నాం. త్రిపురములోని ముగ్గురు రాక్షసులు ఉండేవాడు. విద్యున్మాలి, తారకాక్షుడు, కమలాక్షుడు. విద్యున్మాలి, తారకాక్షः, కమలాక్షः इति त्रयः राक्षसाः आसन्। तादृश एतेषां सर्वेषामपि पराक्रमस्तावत् अत्यधिकः। ते सर्वेपि ब्रह्माण्डम् अधिकृत्य आराधनं कृतवन्तः। तादृश आराधनेन प्रीतः वरं ददौ। कः वरं किम् अपेक्षितम् इत्युक्ते अस्माभिः
यदा यदा यत्र यत्र गन्तुम् इष्टं वर्तते तत्र तत्र गन्तुं शक्नुमः। स्वकीय नगराणि निर्माय नगरेण सह उपरि चलामः आकाशे। इत्येवं तादृश वरं पृष्टवन्तः तौ द्वावपि। तादृश वरं लब्ध्वा दग्ध्वा भित्त्वा च भुक्त्वा च दैत्यपुरत्रयमपि प्रसादितवान्। तादृशे ब्रह्मणः अनुग्रहविशेषेण त्रयः अपि नमः सर्वात्मने तुभ्यं शङ्करायार्तिहारिणे रुद्राय नीलरुद्राय कद्रुद्राय प्रचेतसे। एवं रूपेण त्रिपुर परिपालकः भूत्वा राक्षसाः तत्र तत्र गगने सञ्चरन्तः देवलोकं गत्वा इन्द्रं निर्भत्स्य बहिः प्रेषितवन्तः। दैत्याः तादृश गर्वेण ननृतुः मुमुदुश्चैव जगुर्दैत्याः सहस्रशः ते सर्वेपि त्रिलोकसञ्चारिणः भूत्वा स्वकीयपुरेण पुरैः सर्वानपि दुःखितान् कृतवन्तः। तादृशरूपेण तेषां दैत्यानां चेष्टां दैत्यानां कर्मणा पीडिताः सन्तः देवाः पराजिताः सन्तः ध्वस्तवीर्याः सर्वेपि देवदेवेशं विष्णुं स्तुतवन्तः। विष्णुस्तावत् अहम् अशक्तः, तदानीं सर्वेपि वयम् ईश्वरं प्रार्थयामहे इत्येवं कृत्वा ईश्वरस्य निकटे गत्वा ईश्वरं स्तुतवन्तः। स्तुत्वा भवानेव अस्मान् रक्षितुं समर्थः, एतादृश त्रिपुरान् संहर्तुं त्रिपुरसंहारे समर्थः इति एवं प्रार्थितवन्तः। तत्र स्तोत्रम् एतद् बहु सुन्दरमस्ति। तादृशस्तुतिं श्रुत्वा महेश्वरः स्तुतस्त्वेवं सुरैर्विष्णोः जपेन महेश्वरः झटित्येव स्वकीयगणैः गणान् सर्वानपि प्रार्थितवान्। रथादिकं सज्जीकृतवान्। भूमिः एव रथः इत्येवम् अन्यत्र पुराणेषु वर्णितमस्ति। भूमिः एवं भगवान् विष्णुः शररूपेण आसीत्, चन्द्रसूर्यो रथचक्ररूपेण आस्ताम् इत्येवं रूपेण ब्रह्मा च सारथिः इत्येवं दिक्पालकाः अश्वाः इत्येवं रूपेण विचित्ररथेन सः रथमारूढः सन् पुरारिः, स एव पुरारिः इति नाम ईश्वरः एकेनैव बाणेन त्रिपुरसंहारं कृतवान्, पुराणि त्रीण्यपि दग्धवान् इत्येवम् अन्यत्र पुराणेषु लभ्यते। एवम् अत्र तादृश स्वकीय धनुषा बाणं प्रयुज्य पुराणि त्रीण्यपि नाशितवान्, एवं राक्षसान् हतवान् इत्येवं रूपेणैव अत्र वर्णितमस्ति। न विस्तृतरूपेण वर्णितमस्ति, कापि कथा विस्तृतरूपेण न वर्णिता अस्ति। इव लघुरूपेणैव कथाः वर्णिताः प्रायशः। तः त्रिपुरदाहः इत्येवं विद्युन्माली तारकाक्ष कमलाक्षाणां त्रयाणामपि संहारः त्रिपुरदाहः इत्येवं। तदनन्तरं च तस्य स्तुतिः। अनन्तरं लिङ्गपूजा कर्तव्या, कथं कर्तव्या, लिङ्ग अर्चनविधिः, लिङ्गभेदाः विस्तृततया कथिताः अस्ति। बाणलिङ्गम् अस्ति, एवं स्फटिकलिङ्गम्, एवं दारुलिङ्गम् इत्येवं रूपेण शिलालिङ्गम्, सिकतालिङ्गम् इत्येवं लिङ्गभेदाः अत्यधिकतया तत्र तत्र वर्णिताः सन्ति। किञ्च पापव्यपोहनस्तवम् स्तवः इत्येवम् अत्युत्तमस्तवः कश्चन अत्र अस्ति। सः अतीव विशिष्टः वर्तते। सः अवश्यमेव स्तवः पठनीयः अस्ति। सर्वमपि अतीव नाम अस्माकं
सर्वेषामपि देवानां कृते अस्माकं या प्रार्थना वर्तते तादृशप्रार्थनारूपेण अस्माकं सर्वेषामपि यद्यत् पापं कृतमस्ति यद्यज्जन्म कृतं पापम् इति रथसप्तम्यां यथा वयं वदामः मन्त्रान् तद्वत् एव अत्र यद्यत् पापम् अस्ति तत् सर्वमपि व्यपोहतु इत्येवं शिवमारभ्य सर्वानपि तत्र देवान् प्रार्थयते तादृशप्रार्थनारूपम् अस्ति एतद् पापव्यपोहनस्तवः इत्येवं पापव्यपोहनम् इत्यत्र नाम न कृतं व्यपोहनस्तवम् इति कस्य व्यपोहनं पापस्य व्यपोहनं यतः पापव्यपोहनं स्तवं वक्ष्ये सर्वसिद्धिप्रदं शुभं नन्दिनश्च मुखात् श्रुत्वा कुमारेण महात्मना नन्दिनश्च मुखात् श्रुत्वा कुमारेण महात्मना नन्दिमुखात् कुमारः नाम कार्तिकेयः श्रुतवान् कार्तिकेयमुखात् व्यासः श्रुतवान् व्यासेन इदानीं कथ्यते इत्येवं वदति व्यासाय कथितं तस्मात् बहुमानेन वै मया इदानीं सूतः वदति अहं भवद्भ्यः उपदिशामि इत्येवं वदति नमः शिवाय शुद्धाय निर्मलाय यशस्विने दुष्टान्तकाय शर्वाय भवाय परमात्मने पंचवक्त्रो दशभुजः इत्येवं शिवध्यानैकसम्पन्नः समे पापं व्यपोहतु पद्मासनस्थः सोमेशः पापम् आशु व्यपोहतु ईशानः पुरुषः सैव अघोरः सद्य एव च इति नाम ईश्वरस्य पंचमुखानि सन्ति तदपि अस्माभिः अवश्यमेव ज्ञातव्यं भवति शिवः एव रूप पंचकं गृहीतवान् इत्येवं सर्वत्रापि अस्ति विशिष्य आगमेषु एवं मंत्रवेदेषु अपि कथितमस्ति अतः सद्यो जातः वामदेवः अघोरः तत्पुरुषः ईशानश्चेति पंचमुखान् ईश्वरस्य अतः एव तस्य पंचमुखः इत्येवं नाम अस्ति ब्रह्मणः चतुर्मुखत्वम् अस्य च पंचमुखत्वं सद्यो जातः वामदेवः अघोरः तत्पुरुषः ईशानः तेषाम् उत्पत्तिः तेषां महिमा प्रत्येकम् एकैकस्य पूजनं कथं कर्तव्यम् इति एवं तत्र वर्णितमस्ति एतत् पंचमुखानि आहत्य पंचब्रह्म इत्यपि आगमेषु एवं शैवपुराणेषु च कथ्यते वीटिकेण्टंटे सद्योजातं प्रपद्यामि सद्योजाताय वै नमः वामदेवाय नमो ज्येष्ठाय नमः इत्येवं अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः अनि तत्पुरुषाय विद्महे महादेवाय धीमहि अट्ला एवं विध ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति इत्येवं रीत्या सर्वेषामपि मुखानां नाम एतादृशरूपाणां वर्णनम् अस्ति तान् प्रत्येकम् अत्र पापं व्यपोहतु इत्येवं वदति ईश्वरः शिवध्यानैकसम्पन्नः समे पापं व्यपोहतु श्रीकण्ठः श्रीपतिः श्रीमान् शिवध्यानपरायणः शिवार्चन रथः साक्षात् समे पापं व्यपोहतु अत्युत्तमः स्तवः एतादृश स्तोत्रम् अवश्यं पठनीयं भृङ्गिरिटः स्कन्दः चण्डः चण्डिकेशः त्रयोविंशति महदाद्य ये वर्तन्ते ते सर्वे एवं स्त्री देवताः मनोन्मनी महादेवी मायावी मंडनप्रिया मायया सर्वं ब्रह्मा विष्णुः ईशानः आकाशं पंचभूतानि स्कन्दः शक्तिधरः शान्तः सेनानी शिखिवाहनः चतुर्भिस्तनुभिर्नित्यं सर्वासुर निबर्हणः देवसेनापति श्रीमान् देवसेनापतिः एवं कार्तिकेयः एवं विघ्नेशः एते सर्वेपि मां रक्षन्तु मम पापं व्यपोहतु इत्येवं रीत्या तस्य एवं अप्सरसः इन्द्रादि दिक्पालकाः महाविष्णुः तस्य अनुचराः ग्रहाः एवं मासाः नक्षत्राणि एते सर्वेपि मया यानि पापानि कृतानि अस्ति तानि सर्वाण्यपि व्यपोहतु व्यपोहन्तु इत्येवं रीत्या व्यपोहन्तु व्यपोहन्तु इत्येव
चतुर्थपादः भवति। तादृशरूपेण अतिमुख्यं प्राधान्यमर्हति एतत्। सः सद्यो जातः वामदेवः अघोरः तत्पुरुषः ईशानः तेषां प्रत्येकं फलम् अस्ति, कार्यमस्ति। ईश्वरः एकः एव, परन्तु एतादृशरूपं गृहीत्वा किं करोति? सद्यो जातः सृष्टिं करोति, वामदेवः स्थितिं पालनं च करोति, अघोरः लयं करोति, तत्पुरुषः आवरणं नाम माया यत् पाशः इति विद्यते, पति पशु पाशः इति विद्यते, तादृश पाशस्य कारणं, पाशेनैव संसारः भवति। पुनरपि जननं पुनरपि मरणम् इत्यादिकमपि आवरणमेव। तादृश आवरणं तत्पुरुषः करोति। तस्य विमोक्षणं कथं भवति? ईशानरूपेण वर्तमानस्य ईश्वरस्य अनुग्रहेण, शिवस्य अनुग्रहेण कारुण्यमूर्तिः सः। अतः कारुण्यं तस्य कार्यम्। ईशानस्य कार्यं तावत्, ईशानरूपशिवस्य कार्यं तावत् अनुग्रहः कारुण्यम् इत्येवं तस्य कार्यं वर्तते। एवं रूपेण प्रत्येकं पञ्चमुखः ईश्वरः प्रत्येकं जगत् परिपालयति इत्येवं ओंकारस्य स्वरूपं वर्णितमस्ति। सदाचारमधिकृत्य एकः अध्यायः अस्ति, तद् अवश्यं ज्ञातव्यं। तत्र बहवः विषयाः ताः इदानीं समयः नास्ति। चक्षुः पूतं चरेत् मार्गं, मन्त्रपूतं समाचरेत्, वस्त्रपूतं जलं पिबेत्, सत्यपूतं वदेत् वाक्यं, मनःपूतं समाचरेत् इत्येवम्। अघोर इत्येवम् एतेषां जपः कथं कर्तव्यः? गुरोः महिमानमधिकृत्य सदाचारे एव बहु उक्तः अस्ति। गुरोः अनुग्रहविशेषेणैव वयं सर्वेपि अनुग्रहं प्राप्नुमः, परमेश्वरं गच्छामः इत्येवं रीत्यापि तत्र वर्णितमस्ति। पाशुपतव्रतमधिकृत्यापि बहु उक्तमस्ति। गुरोः अनुग्रहविशेषेणैव वयं सर्वेपि संसारं तरामः। न केवलं संसारस्य, यत्किमपि अस्माभिः प्राप्तव्यं चेत् तत् गुरोः अनुग्रहेणैव भवति इत्येवं रीत्या गुरोः अनुग्रहविशेषः अवश्यमेव सर्वैः प्राप्तव्यः, येन विना अस्माभिः किमपि न प्राप्तुं शक्यते इत्येवं रीत्या तस्य गुरोः माहात्म्यं तावत् वर्णितमस्ति। अनन्तरम् ओंकारस्य लक्षणं सदाचारानन्तरं नृसिंहदमनम् इति विद्यते। भगवान् विष्णुः प्रह्लादस्य रक्षणाय यदा नरसिंहरूपं गृहीतवान्, तत्र अतीव क्रुद्धः सन् येन केनापि प्रकारेण सः शान्तः नाभवत् इत्येवं रूपेण तस्य क्रोधस्य शमनं तावत् अवश्यमेव कर्तव्यम् इति रीत्या ईश्वरं सर्वेपि प्रार्थितवन्तः। कदापि सः यथा कथञ्चिदपि शमं नेष्यति इति ईश्वरं सम्प्रार्थितवन्तः सर्वेपि देवाः। तान् रक्षितुम् ईश्वरः वीरभद्रम् आज्ञप्तवान्। वीरभद्रः तावत् नाम ईश्वरस्य रूपमेव वीरभद्रः अपि। सः शरभरूपं गृहीतवान्। शरभरूपं गृहीत्वा नरसिंहस्य उग्रतायाः शान्तिं कृतवान् इति उच्यते। तादृशरूपेण शरभावतारे नृसिंहदमनम् इत्येवं वर्तते। नृसिंहस्य दमनं नाम तस्य क्रोधस्य शमनं। तादृशशमनस्य कथा शरभप्रादुर्भावः वर्तते। अनन्तरम् अतीव संग्रहतया जलन्धर नाम राक्षसस्य वधः इत्येवं वर्णितमस्ति। एतादृशपर्यन्तम् अस्माभिः नाम पूर्वभागः दृष्टः अस्ति। पूर्वभागे एतावत् पर्यन्तं वर्णितमस्ति। एवं सहस्रनामभिः विष्णोः पूजा इत्यपि वर्णितमस्ति।
सुदर्शनचक्रप्राप्तिः ईश्वरस्य प्राधान्यम् इदानीं वर्णितम् इति उक्तं खलु मया पूर्वमेव। अतः विष्णोः सुदर्शनप्राप्तिः कथं जाता इत्येवं रीत्या इत्येवं पृष्ट्वा तदानीं विष्णुस्तावत् ईश्वरम् आराधितवान् सहस्रनाम नामभिः सहस्रकमलैः आराधितवान् तं परीक्षितुं विष्णुस्तावत् ईश्वरस्तावत् एकं पद्मं गृहीत्वा अन्यत्र स्थापितवान्। एकस्य पद्मस्य अभावेन सः किं करिष्यति, कथं तत्र आराधनं भविष्यति इत्येवं रीत्या ईश्वरः परीक्षां कृतवान् तस्य विष्णोः भक्तिं। तदानीम् अन्तनामस्य नाम सहस्रनाम्नः अन्ते यद् नाम विद्यते तेन नाम्ना ईश्वरम् अर्चितुं नाम कमलस्य अभावेन कथम् अर्चामि इत्येवं तस्य मनसि खेदः आसीत्। तदानीं विष्णुः तावत् पद्माक्षः खलु, अतः पद्मनेत्रः इत्येवं तस्य पुण्डरीकाक्षः इति नाम। अतः स्वकीय नेत्रम् उत्पाट्य शिवलिङ्गम् अर्चितवान्। अतः तस्य सहस्रकमलव्रतस्य पूर्तिः तावत् आसीत् इत्येवं रीत्या इत्येवं तत्र वर्णितमस्ति। झटित्येव परमेश्वरः तदा आविर्भूतः लिङ्गात्। पृष्टवान् च किम् अपेक्षते इति। तदानीं सः सुदर्शनचक्रम् अपेक्षते, कृपया अवश्यमेव ददातु इत्येवं प्रार्थितवान्। एवं रूपेण महाविष्णुः सुदर्शनं प्राप्तवान् इत्येवम् एतादृश रूपेण पूर्वभागः समाप्तः अस्ति। उत्तरभागे तावत् अतीव लघु नाम प्राधान्येन लिङ्गार्चनम् एवं पञ्चमुखानाम् आराधनम् इत्यादिकमेव प्राधान्येन वर्णितमस्ति। तथापि काश्चन कथाः तत्र वर्णिताः सन्ति। कौशिकचरित्रम् इत्येवं प्राप्तमस्ति, इत्येवं वर्णितमस्ति उत्तरभागे। उत्तरभागे तावत् पञ्चपञ्चाशत् अध्यायाः। तादृश अध्यायेषु सकलं निष्कलम् इत्येवं लिङ्गस्य भेदाः, शिवाद्वैतं, निष्कललिङ्गं, सकललिङ्गम्। अत्र लिङ्गं तावत् अस्माभिः एतद् अवधार्यं यत् सकलनिष्कलरूपं द्वयमपि मिलित्वा लिङ्गरूपेण आराध्यते। नाम तस्य ईश्वरस्य यथा वा वयं गङ्गाधरः त्रिनेत्रधारी इत्येवं रूपेण पश्यामः, तादृश शिवस्तावत् सकलः शिवः इति सकलत्वं। निष्कलत्वं भवति यत्र रूपं न भवति। संपूर्णतया ईश्वरस्य तत्र करचरणादि रूपं तत्र द्रष्टुं न शक्यते, केवलं लिङ्गमेव। अतः संपूर्णतया निराकारत्वमपि नास्ति। यतः लिङ्गं विद्यते खलु, तत्र आकार शिलारूपेण वर्तते खलु। अतः तादृशलिङ्गं तावत् ईश्वरस्य रूपम् अस्ति, निरूपमपि अस्ति, स्वरूपमपि अस्ति। अतः निष्कलमपि अस्ति, सकलमपि अस्ति इति सकलनिष्कललिङ्गम्। एवं लिङ्गे अपि त्रिविधं वर्तते, निष्कललिङ्गं, सकललिङ्गं, सकलनिष्कललिङ्गम् इति। प्रायशः लिङ्गं तावत् सकलनिष्कलरूप शिवस्य रूपमेव इत्येवं रूपे। एवं शिवमूर्तिप्रतिष्ठा, शिवालयप्रतिष्ठा, शिवार्चनाविधिः, पुष्पफलनैवेद्यादिकं कथं कर्तव्यं, कस्य कस्य किं किं फलं, धूपदीपनैवेद्यादिकफलम् इत्येवं रूपेण वर्तते। गुरुमहिमा मध्ये अपि यो गुरुः स शिवप्रोक्तः। यः गुरुः वर्तते सः साक्षात् शिवः एव। यथा शिवः तथा विद्या, यः शिवः स गुरुस्मृतः। शिव एव गुरुः, गुरुरेव शिवः। शिवः प्रीतश्चेत् गुरुस्तुष्टः, गुरुस्तुष्टश्चेत् शिवः अपि तुष्टः स्यात्। एवं पञ्चाक्षरस्य महिमा इत्येवमपि वर्णितमस्ति पूर्वस्मिन् नाम भागे। उत्तरभागे प्रधानतया किं किं तत्र वर्तते इति संक्षेपरूपेण अहं
उपस्थापयामि वदामि। यतः समयः इदानीं समापनसमयः निकटे अस्ति। कौशिकचरित्रम् इति कस्यचित् चरित्रम् अस्ति। कौशिकः शिवभक्तः आसीत्। सदा गायन् आस्ते। सः किमपि न जानाति। सः केवलम् ओं नमः शिवाय, ओं नमो भगवते वासुदेवाय इति मया पूर्वमेव कथितं। लिङ्गपुराणे विष्णोः अपि स्तवः अस्ति। विष्णोः अपि कदाचित् प्राधान्यं वर्तते। यत्र यासु कथासु विष्णोः स्तुतिः अपि अस्ति। तादृशकथा अस्ति कौशिकचरित्रम् इति। कौशिकः विष्णुभक्तः, परमविष्णुभक्तः सः अस्ति। पद्मा तस्य च प्रतिदिनम् आहारं ददाति। तस्य अन्नादिकं ददाति। पद्माक्षः इति नाम। एवं मालवः मालवी इत्यपि दम्पती। एते त्रयः अपि मिलित्वा कौशिकस्य उपचारं कुर्वन्ति। तेन च अत्यन्तं प्रीतः विष्णुः कौशिकस्य गाणपत्यं ददाति। नाम विष्णोः गणः यः भवति, परिचाराः, तेषां परिचराणां सर्वेषामपि विष्णुगणस्य आधिपत्यं ददाति कौशिकाय। तादृश भक्तः कौशिकः। तस्य च अन्नादिदानेन यः उपकृतवान् पद्माक्षः नाम, तस्य धनाध्यक्षपदवीं दत्तवान् महाविष्णुः, श्रीमन्महाविष्णुः, भगवान् विष्णुः। एवं मालवी मालवः इत्येवं दम्पती ये आस्ता, तयोः दम्पत्योः पुनस्तावत् दिव्यरूपप्राप्तिं प्रसादितवान् सः परमेश्वरः, सः श्रीमहाविष्णुः इत्येवं कौशिकचरित्रं वर्तते। अनन्तरं गानबन्धुः इति कश्चन गायकः अस्ति। सः गायकः सर्वदा गानसमये गानमेव करोति। किमपि न जानाति। सः केवलं गानमेव तस्य कार्यं। सर्वदा हरेर्गानं, हरेः कीर्तनानि इत्येवं सर्वदा सः कुर्वन् आस्ते। तादृश गानबन्धुः कश्चन उलूकः। नाम वस्तुतः सः मनुष्यः नास्ति। गानबन्धुः गानविद्या प्राप्तव्या इत्येवं तस्य इच्छा आसीत्। सः नारदस्य, नाम क्षन्तव्यं, नारदस्य गानविद्या कथं प्राप्ता इति, नारदेन कथं प्राप्ता इति विषये अत्र कथा भवति। नारदस्य महती इच्छा आसीत् गानं समीचीनतया कर्तव्यं, गानविद्या गन्धर्वविद्या प्राप्तिः इति। तदानीं सः अहं सर्वम् अधीतवान् इति कृत्वा आत्मानम् एवं चिन्तयति स्म, अहं महागायकः इति। परन्तु भगवान् उक्तवान्, तुम्बुरु समः त्वं न आसि इत्येवम् उक्तवान्। तदानीं मनसि खेदं लब्ध्वा अत्र प्रार्थयते स्म विष्णुं, कथं मया गानविद्या प्राप्तव्या, कुतः प्राप्तव्या इत्युक्ते, गानबन्धुः इति कश्चन उलूकः वर्तते। तस्य उलूकस्य निकटे गत्वा गान्धर्वविद्याम् अधीष्व इत्येवं वदति। तत् श्रुत्वा झटित्येव नारदः गानबन्धोः निकटे उलूकः గుడ్లగూబ అంటారు. ఆ గుడ్లగూబ దగ్గర నుంచి గానాన్ని నేర్చుకున్నారట నారద మహర్షి. ఆ నారద మహర్షి నేర్చుకున్న తర్వాత కూడా చాలా కాలానికి తుంబురునికి సమంగా నువ్వు గానం చేయలేవు, అతనికి తుల్యుడిగా అవలేవు, సమానంగా అవలేవు అని మహావిష్ణువు చెప్పడంతో మళ్ళీ గాన విద్యను నేర్చుకుని దానికి కావలసినటువంటి నియమాలన్నీ కొన్ని ఉన్నాయి. తల ఆడించకూడదు, తల పైకి చూడకూడదు, ఇట్లా అంతా చాలా నియమాలు చెప్పబడినాయి ఈ యొక్క లింగ పురాణంలో. ఆ విధంగా నేర్చుకోవాలి, ఆ గాన విద్యని మనం నేర్చుకోవాలని కొన్ని విషయాల్ని చెప్పడం జరిగింది. ఆ తర్వాత శ్రీమతి ఉపాఖ్యానం అనేటువంటి ఒక ఉపాఖ్యానం ఉన్నది.
ఆ ఉపాఖ్యానంలో నారదుడు పర్వతుడు అనేటువంటి ఇద్దరు పోటీపడి ఒక ఆమెని శ్రీమతి అనేటువంటి అంబరీషుని యొక్క పుత్రికని వివాహం చేసుకోవడానికి ఇష్టపడుతున్నారు. అలా శ్రీమతి ఆఖ్య పుత్రి ఆసీత్ అంబరీషస్య. సహ అంబరీషः యుక్తవయసి నామ యౌవనే తస్యాः వివాహం कर्तुं प्रयत्नमकरोत्. तदानीं पर्वतः नारदः द्वावपि आगत्य तस्याः सौन्दर्यं दृष्ट्वा मोहितौ आस्ताम्. झटित्येव आवयोर्मध्ये कमपि वृणु इत्येवं प्रार्थितवन्तौ. तदानीं तत्र राजा वदत् स्वयंवरम् आयोजयिष्यामः इत्येवं. स्वयंवरम् आयोजितं. स्वयंवरः आयोजितः. स्वयंवरे महाविष्णोः सकाशे नारदः प्रार्थितवान् स्वयंवरे पर्वतस्य मुखं यथा मर्कटवत् भाति కోతి ముఖంతో ఎట్లా కనబడతాడో ఆ విధంగా మీరు చేయాలి, నాకు సహాయం చేయాలి. నా యొక్క ముఖం బాగా సౌందర్యంగా కనబడాలి, పర్వతుని ముఖం కోతి ముఖంగా కనబడాలి అనేటువంటి వరాన్ని కోరాడు అన్నమాట. సరే అన్నాడు. విష్ణువు కూడా ఒప్పుకున్నాడు. పర్వతుడు వెళ్ళాడు. పర్వతుడు కూడా అదే వరం కోరుకున్నాడు. అంటే ఏంటి? నారదుడి ముఖం అనేటువంటి కోతి ముఖంగా ఉండాలి. నారదస్య ముఖం యథా మర్కటవత్ భాతి తథా కర్తవ్యం ఇత్యేవం పర్వతः अपि ప్రార్థితవాన్. తదపి అంగీకృతవాన్ విష్ణుః. తదనీం స్వయంవరः ఆయోజితः. స్వయంవరే ద్వావపి దృష్టవతి కన్యా सा श्रीमती. तत्र द्वावपि मर्कटमुखौ सञ्जातौ. यदा यदा इयं कन्या पश्यति तदा तदा तयोर्द्वयोरपि मुखं मर्कटवत् भाति. अतः द्वावपि त्यक्त्वा मध्ये कश्चन सुन्दरः पुरुषः आसीत्. स एव विष्णुः एव तादृश अवतारं स्वीकृत्य तत्र आगतवान्. विष्णोः गले सा वरमालां क्षिप्तवती. वरमाला अलङ्कृतः विष्णुः तां श्रीमतीम् अम्बरीषस्य पुत्रीं वैकुण्ठं नीतवान्. तदा द्वावपि कलहायमानौ आस्ताम्. त्वया एव वयम् एवं प्रतारितौ इत्येवं रीत्या आसीत्. एवं कथा प्रवर्तते. अतः द्वयोः कलहः एवं न कर्तव्यः इत्येवं रीत्या सा कथा प्रचलति. एतद् कथाद्वयमपि विष्णोः प्राधान्यम् अधिकृत्य वदति. सः शिवस्य हृदयं विष्णुः, विष्णोश्च हृदयं शिवः. यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः इति रीत्या यथा स्मृतिवाक्यं वर्तते तादृशरीत्या द्वयोः अपि अभेदः एव प्राधान्यम् अत्र तदा वर्णितः अस्ति. तदनन्तरं च मुख्यतया शिवस्य अष्टमूर्तयः पंचमूर्तयः नाम ईशानः तत्पुरुषः इति पूर्वम् उक्तं खलु, तदेव. अत एव त्यागराज स्वामी इति संगीत त्रिमूर्तिषु एकः वर्तते प्रसिद्धः. तस्य कृतिषु अपि एवमेव वर्तते. नाद तनुमनिशं शङ्करं नाद तनुमनिशं शङ्करं सद्योज नमामि ते शिरसा मनसा नादतनुम् अनिशं नादतनुं. तदा उत्तरार्धं पश्यतु चरणं. सद्यो जातादि पञ्चवक्त्रजं सरिगमपधनी वरसप्तस्वर विद्यालोलं विदलितकालं विमल हृदय त्यागराजपालं विमल हृदय त्यागराजपालं नादतनुम् अनिशं सद्यो जातादि पंचवक्त्रजं. सद्यो जातादि पंचवक्त्रजं तदेव वर्णितमस्ति. ईशान तत्पुरुष अघोर वामदेव सद्यो जातादि पंचवक्त्रजं पंचमुखः परमेश्वरः. तादृश अर्थं मनसि कृत्वा एव त्यागराज स्वामी योगिनः एवं रचितवन्तः. अनन्तरं शिवध्यानविधिः अन्ते वर्णितः अस्ति.
शिवध्यानविधिना तत्र शिवयोगः समाप्तिमेष्यति। त्र्यम्बकमहिमा उक्ता वर्तते, द्वित्रिनिमेषेषु अहं समापयिष्यामि, चिन्ता मास्तु। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् इत्येवं मन्त्रः अवश्यमेव जपनीयः। मृत्युञ्जय पूजा अनुष्ठान विधि अन्ते एवं त्र्यम्बक मंत्र महिमा वर्णितः अस्ति। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् इत्यत्र अकार मकार अकार उकार मकाराणां त्रयाणामपि वाचकः इत्येवं वदति। त्र्यम्बक पदस्य व्याख्यानम् अत्र लभ्यते। त्र्यम्बकम् इत्यत्र महामन्त्रस्य तादृश अर्थः यत् ओंकार स्वरूपम् अत्र वर्णितमस्ति त्र्यम्बक शब्देन इत्येवं ओंकारमयः शिव अकारोकार मकाराणां मात्राणामपि वाचकः अकार उकार मकाराणां त्रयाणामपि मात्राणां वाचकः त्र्यम्बक शब्दः। एवं अन्यः अपि अर्थः अत्र वर्णितः। सोमस्य सूर्यस्य अग्नेश्च एतत् त्रयस्यापि आराधनं क्रियते अस्माभिः। नाम तस्य अम्बक इति सर्वे वदन्ति नेत्रम् इति। अत्र तु त्रीणि अम्बकानि यस्य सः इत्येवं वर्णयन्ति, परन्तु अत्र एवं न वर्णितमस्ति। अकार उकार मकाराणां मात्राणां वाचकः त्र्यम्बकशब्दः। एवं सोमस्य चन्द्रस्य सूर्यस्य वह्नेश्च, वह्नेः नाम अग्नेश्च, एतत् अग्नित्रयस्य अपि आराधनं सूचनम् अनेन त्र्यम्बकशब्देन क्रियते। एवम् अन्यः अपि अर्थः अम्बा उमा, उमया सहितः महादेवः एव त्र्यम्बकः इत्येवमपि कथितं। त्रि अम्बकः, अम्बकः नाम नेत्रम् अम्बकानि इत्येवं बहुत्र अस्माभिः श्रूयते, ज्ञातं स्यात्, परन्तु अम्बया सहितत्वम् अत्र वर्णितम् अस्ति। ततः त्र्यम्बकस्य एतादृश अर्थः अस्ति। एवं सुगन्धिः इत्यस्य यथा वा पुष्पस्य अतिशोभनः गन्धः आगच्छति, तथा परमेश्वरस्य शम्भोः गन्धः सर्वत्र जगति व्याप्तः अस्ति। तादृश तस्मात् सुगन्धस्तस्य लोकेऽस्मिन् वायुर्वाति नभस्थले तस्मात् सुगन्धिस्तं देवं सुगन्धिं पुष्टिवर्धनम्। पुष्टिः, पुष्टिवर्धनस्यापि पुष्टिः नाम बीजस्य सर्वस्यापि अभिवृद्धिः, आयुषः अभिवृद्धिः, शरीरस्य पुष्टिः नाम बलम् इत्यादिकं, मनोबलं शरीरबलं सर्वमपि वर्धते अनेन मन्त्रेण। अतः पुष्टिवर्धनम् इत्यस्यापि एवं मृतेनानेन मां पाशात्, पाशात् मोचनं मृत्योः बन्धनात् मुक्षीय भवतेजसा, भवस्य तस्य तेजसा वयं दीर्घमायुः प्राप्नुमः इत्येवं त्र्यम्बक मन्त्रस्य व्याख्यानम् अत्र बहु सुन्दरतया लभ्यते। अन्ते नाम द्वितीय भागे नाम उत्तरभागस्य अन्ते एवं वर्णितमस्ति। तस्मात् सर्वं परित्यज्य, तस्मात् अस्माभिः किं कर्तव्यं, यदा यदा कालः नाम उर्वारुकमिव, नाम पक्वस्य फलस्य उर्वारुकं नाम దోసకాయ కీర దోసకాయ అంటాం, దానిని ఉర్వారుకము అని పేరు అన్నమాట. ఎలాగైతే పండినటువంటిది తన యొక్క ఆ కాడను విచ్చుకొని కింద పడుతుందో ఆ విధంగా ఈ సంసారం అనేటువంటిది వ్యాధి మొదలైనటువంటి బంధనములు ఏవైతే ఉన్నాయో ఆ మృత్యు యొక్క బంధనాల నుంచి, ఈ సంసారం అనేటువంటి బంధనం నుంచి మనకి ముక్తి అనేటువంటిది లభిస్తుంది అనేటువంటిది ఈ యొక్క మంత్రం యొక్క సారం. అలాగే దీర్ఘమైనటువంటి ఆయుష్ లభిస్తుంది, రోగములు ఏవైనా ఉంటే అవి కూడా పోతాయి అనేటువంటిది. బంధనం అనేటువంటిది బహువిధములైన బంధములు అనమాట. ఆ బంధములన్నిటి నుంచి కూడా విముక్తి కలుగుతున్నది అని చెప్తాడనమాట. ఎలా కలుగుతుంది, ఎలాగైతే పండినటువంటి ఆ యొక్క దోసకాయలు కీర దోసకాయ అంటాం, ఈ యొక్క ఉర్వారుకం అంటాం సంస్కృతంలో. ఈ ఉర్వారుకం యథావా తత్ర జటిత్యేవ భూమౌ పతతి తద్వత్ మయా కాలే కాలే ప్రాప్తే యథావా భవతి తథా
మమ ఆయుః నామ మమ సంసారబంధనం యత్ వర్తతే తాదృశబంధనాత్ మోక్షः అవశ్యమేవ భవేత్ ఇత్యేవం రూపేణ వ్యాధ్యాదిరూపేణ యద్ మృత్యోः సహాయకాः ये वर्तन्ते तेषामपि तेभ्यः अपि मम तादृशबन्धनादपि मम मोक्षः यथा स्यात् तथा कुरु इत्येवं मन्त्रस्य अर्थः तादृश प्रभावशाली अयं मन्त्रः एवं मंत्रविधिं ज्ञात्वा मंत्रार्थं भावयन् शिवलिंगं समर्चयेत् तस्मात् सर्वं परित्यज्य त्र्यंबकं उमापतिं त्र्यंबकेन मंत्रेण पूजयेत् सुसमाहितः అలాగే ఈ యొక్క మంత్రము చేత ఆరాధనము చేయవలసినదిగా ఆయన ఈ యొక్క శివపురాణంలో వ్యాసుల వారు ఉపదేశిస్తున్నారు సూత మహాముని ద్వారా. ఆయన శిష్యుడైనటువంటి సూత మహాముని యొక్క ద్వారా అద్భుతమైనటువంటి ఈ ఉపదేశాన్ని చేశారు. ఈ విధంగా లింగ పురాణం తర్వాత యోగములు 5 విధములుగా చెప్పబడుతున్నది అన్నమాట. మంత్రయోగం, స్పర్శయోగం, భావయోగం, అభావయోగం, ఈ విధంగా 5 యోగాలు ఇక్కడ చెప్పబడి దాంతో ఇది ఈ యొక్క శివపురాణము సమాప్తమవుతున్నది అన్నమాట. చివరిగా ఈ యొక్క త్ర్యంబక మంత్రముని ఉపాసన చేసి ఆ మంత్రముతో జపము అలాగే అభిషేకము మొదలైనటువంటి వాటిని చేసి ఆ యొక్క ఈశ్వరుని యొక్క దయకి కృపకి మనం పాత్రులు కావాల్సినదిగా పరమేశ్వరుడు ఈ యొక్క సూత మహాముని యొక్క రూపంలో వ్యాసుల వారి చేత మనము ఉపదేశింపబడ్డాము. కాబట్టి ఈ యొక్క ఈశ్వరుని యొక్క ఆరాధనతో పరమేశ్వరుని ఆరాధించి ఈ యొక్క విపులమైనటువంటి అర్థాన్ని తెలుసుకుని ఏవైతే యోగములు ఉన్నాయో అవన్నీ యోగములు చేయలేకపోయినా కూడా ఈ యొక్క ఈశ్వరు యొక్క స్తుతిని, పరమేశ్వరుని యొక్క స్తుతిని చేస్తూ సర్వదా సర్వకాలము ఈ లింగమును అభిషేకము చేస్తూ లింగమును అర్చన చేస్తూ పరమేశ్వరుని యొక్క అనుగ్రహమునకు పాత్రులు కావాల్సినదిగా ఈ యొక్క వ్యాస మహాముని మనకి ఉపదేశిస్తున్నారు. ఈ విధంగా నాకు ఈ యొక్క లింగ పురాణం యొక్క సంగ్రహముగా చెప్పవలసినది ఇక నన్ను కోరినటువంటి ఈ యొక్క సంస్కృత అకాడమీ అధికారులందరికీ కూడా నా యొక్క కృతజ్ఞతల్ని సభ ద్వారా తెలుపుకుంటున్నాను. సర్వే జనా సుఖినో భవంతు. స్వస్తి. అద్భుతం అండి, చాలా చక్కగా ఉంది. మా సంస్కృత అకాడమీ యాజమాన్యానికి కృతజ్ఞతలు. చాలా చక్కగా ఉంది. ఇటువంటి ఉపన్యాసాలను ఏర్పాటు చేసిన మీకు సర్వదా కృతజ్ఞతలు అండి. నమో నమః. కాలాతీతమైందండి ఈరోజు. అడగడానికి కొద్దిగా అది ఇంకా ఎవరైనా అడగండి. 1-2 నిమిషాలలో ఏదైనా తెలుసుకోవాలనుకుంటే గురుగారి నుంచి తెలుసుకోవచ్చండి. అభిప్రాయం. నమస్కారం గురుగారు. నమస్కారం. లీనం గమైతే లింగం అన్నట్టు మేము కూడా మీ లింగ పురాణం లీనమైనామండి. ఈశ్వర అనుగ్రహం. ఏమైనా కొంచెం చెప్పగలిగానంటే అది పరమేశ్వరుని యొక్క అనుగ్రహంగా భావిస్తున్నాను. అంతేనండి. ఏదైనా శివునాజ్ఞ శివైనా కుట్టదు అన్నట్టు ఆయన ఆజ్ఞ ఏదైనా అది అత్యంత విస్తృతమైనటువంటి అనేక అధ్యాయాలు కలిగినటువంటి, అంటే ఒక లింగ పురాణాన్ని గురించి 1 గంట ఒక సార్ధేక గంటలో చెప్పడం అనేటువంటిది కొద్దిగా పరీక్షగానే ఉంటుందండి ఎవరికైనా. కానీ ఏంటంటే ఒక ఔపచారికమైనటువంటి పద్ధతిలో ఒకటి మర్చిపోయాను, 11,000 శ్లోకాలు ఇది. 11. అవును 11,000 శ్లోకాలు. అవును 11,000 శ్లోకాలతో అత్యంత విస్తృతమైనటువంటి మహాపురాణం కాబట్టి, అయినప్పటికీ కూడా గురుగారు చాలా అంటే వారి యొక్క అనుభవాన్ని అంతా జోడించి అనేక విషయాలను ప్రస్తావించడం జరిగింది. తర్వాత ప్రధానంగా మృత్యుంజయ మంత్ర మహాత్మ్యం, అదేవిధంగా పంచముఖాల శివుని యొక్క అష్టమూర్తి స్వరూపం, అలాగే వ్యపోహన స్తవము చాలా ప్రసిద్ధమైనటువంటి చాలా ముఖ్యమైనటువంటి ఆ స్తవాన్ని గురించి వారు చాలా గొప్పగా ప్రస్తావించారండి. వ్యపోహన స్తవము ప్రతి ఒక్కరూ నిత్యము అనుసంధానం చేయదగినటువంటి స్తవం. దాంట్లో అనేక సమయ పాపం వ్యపోహతు, సమయ పాపం వ్యపోహతు అని చాలా మా యొక్క పాపాన్ని పోగొట్టుగాక అనేటువంటి అర్థంలో చాలా విస్తృతంగా వారు వివరించారు.
అదేవిధంగా ఇంకొకటి అంటే నేను చూసినటువంటి లింగ పురాణంలో ఉత్తర భాగంలో 38వ అధ్యాయంలో ఈ వివిధ దేవతా గాయత్రి సంబంధించినటువంటి మంత్రాల వివరణ అంతా కూడా ఉందండి. అవును అవును అవును, ప్రధానంగా ఏంటి అని అంటే మనం కాత్యాయనాయ విద్మహే కన్యాకుమారి ధీమహే అనేటువంటిది వైదిక మంత్రం, ఆర్ష ప్రయోగము, అలాగే అంటే స్త్రీ శబ్దము ఇలాంటివి కొన్ని దీనిపైన ఉన్నాయి. దానికి అనుకూలంగా ఇక్కడ మనకేంటి అంటే కాత్యాయన్యై విద్మహే కన్యాకుమార్యై ధీమహి తన్నో దుర్గా ప్రచోదయాత్ అనేటువంటి ఒక మంత్రం మనకి ఇక్కడ వివిధ గాయత్రి మంత్ర ప్రతిపాదనలో మనకు లింగ పురాణంలో ఉత్తర భాగంలో 48వ అధ్యాయంలో చెప్పబడిందండి. అది నేను చూసినటువంటి కాబట్టి అనేకమైనటువంటి విషయాలు వారు ప్రస్తావించారు. వారికి సంస్కృత పరిషత్ పక్షాన హృదయపూర్వకమైనటువంటి ధన్యవాదాలను సమర్పిస్తున్నాను. అదేవిధంగా అత్యంత శ్రద్ధగా విన్నటువంటి శ్రోతృగణానికి, పెద్దలందరికీ కూడా హృదయపూర్వకమైనటువంటి ధన్యవాదాలను సమర్పిస్తున్నాను. రేపు యథాకాలం 11 గంటలకు మనము ఏంటంటే స్కంద పురాణం అండి. స్కంద పురాణాన్ని గురించి సంస్కృత పరిషత్ నిదేశకులు ఆచార్య పెన్న మధుసూదన్ గారు వారి వ్యాఖ్యానము 11 గంటలకు ఉంది. కాబట్టి యథాకాలం భవంతః సర్వేపి సభాం ప్రవిశంతు ఇది సర్వాన్ సవినయం సంప్రార్థయే. శాంతిమంత్రేణ సభామిమాం సమాపయామః. సర్వే భవంతు సుఖినః, సర్వే సంతు నిరామయాః, సర్వే భద్రాణి పశ్యంతు మా కశ్చిత్ దుఃఖభాగ్ భవేత్. నమః శివాయ శాంతాయ వ్యాసాయ మునయే నమః. ఓం శాంతి శాంతి శాంతి. శాంతి. నమస్కారం. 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 ధన్యవాదాలు గురుజీ. ధన్యవాదాలు గురుగారు. ధన్యవాదాలు గురుగారు. ధన్యవాదాలు. నమస్కారం అండి. నమస్కారం. అందరికీ నా యొక్క ధన్యవాదాలు. ప్రత్యేకంగా అందరికీ కృతజ్ఞతలు. పెద్దవారందరికీ నమస్కారాలు.